சீதாபதி ராம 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 ராம. நான் முன்னாடி சொன்னேன் இல்லையா, புஸ்தகம் வாங்கினேன், போய் சொல்லி வாங்கினேன் அப்படின்னு. அது இந்த பாகவத புஸ்தகம் தான். இந்த பாகவத புஸ்தகம் தான் போய் சொல்லி வாங்கினேன். இந்த பிரம்மஸ்ரீ சுந்தரகுமார சுவாமி கையெழுத்து போட்டு கொடுத்துறாரு. பிரம்மஸ்ரீ சுந்தரகுமார சுவாமி கையெழுத்து போட்டு கொடுத்துறாரு. இந்த பாகவதம் தான் படிக்க வச்சுது. இந்த பாகவதம் தான் என்ன படிக்க வச்சுது. கண்ணை திறந்து விட்ட மாதிரி இருந்தது. கண்ணை திறந்து விட்ட மாதிரி இருந்தது. இந்த புஸ்தகம் தான் பாகவத புஸ்தகம். இதான் அந்த பழைய புஸ்தகம், அண்ணா நகரில் வாங்கின புஸ்தகம், ஃப்ரீயா கொடுத்த புஸ்தகம். ஆனால் இது கொஞ்சம் எழுத்து கொஞ்சம் பெருசாக இருக்கும். அது அப்புறமா வரக்கூடிய பிரிண்ட்லாம் கொஞ்சம் எழுத்து கொஞ்சம் சின்னதாக இருக்கும். பழைய புஸ்தகம் இது வந்து என்னன்னா, இது எழுத்து கொஞ்சம் பெருசாக இருக்கும். இந்த புஸ்தகம் தான் படிக்க தெரியும்னு சொல்லிட்டு வாங்கினேன். அப்புறம் படிக்க வந்துச்சு. இதுதான் இந்த புஸ்தகம் தான் படிக்க வச்சுது. இந்த பாகவதம் தான் படிக்க வச்சுது என்ன. ராம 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 ராம. சரி, நம்ம பாராயணம் பண்ணலாம். ஏற்கனவே நம்ம வந்து பிரம்மதேவருடைய அந்த பகவானுடைய அவதார கதைகள்லாம் சொன்னார் இல்லையா, பிரம்மதேவர் நாரதருக்கு, அதோட பூர்த்தி பண்ணியிருக்கோம். 7வது அத்தியாயம் நினைக்கிறேன், 2வது ஸ்கந்தத்துல 7வது அத்தியாயம். அதை நம்ம அப்போ 8வது அத்தியாயம் பாராயணம் பண்ணலாம். ராம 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 ராம. 7வது அத்தியாயம் பூர்த்தி பண்ணியாச்சு. 8வது அத்தியாயம் பாராயணம் பண்ணலாம். ஸ்ரீ ஹரே நமஹ, ஸ்ரீ ஹரே நமஹ, ஸ்ரீ ஹரே நமஹ. கோபிகா ஜீவனஸ்மரணம் கோவிந்தா கோவிந்தா. ஜெய ஜானகாந்த ஸ்மரணம். ஜெய ஜெய ராம ராம. சகல சாத்மலிக்கு ஜெய். ராம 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 ராம. பாராயணம் பண்ணலாமா? சரி, நம்ம 8வது அத்தியாயம் பாராயணம் பண்ணலாம். 2வது ஸ்கந்தம் 8வது அத்தியாயம். ஸ்ரீமத் பாகவதத்துல 2வது ஸ்கந்தம் 8வது அத்தியாயம் பாராயணம் பண்ணலாம். ராம ராம ராம. श्रीमद् भागवते तृतीय स्कंदे अथ 8मो अध्यायः. राजोवाच ब्रह्मणा चोदितो ब्रह्मण्य गुणाख्याने अगुणस्किच्च यस्मै यस्मै यदा प्राह नारदो देवदर्शनः एतद् वेदितुमिच्छामि. फ्रीயா இருந்தாதான் படிக்கிறதுனால சரி. अथ 8मो अध्यायः. राजोवाच ब्रह्मणा चोदितो ब्रह्मण्य गुणाख्याने अगुणस्किच्च यस्मै यस्मै यदा प्राह नारदो देवदर्शनः एतत् वेदितुमिच्छामि तत्त्वं वेद विदाम्बर. हरिर् अर्बुदवीर्यस्य कदा लोक सुमङ्गलः कथयस्व महाभाग यदाहम् अखिलात्मनि कृष्णे निवस्य नित्सङ्गम मनस्त्यक्ष्ये कलेवरं शृण्वदः श्रद्धया नित्यं प्रणतस्य स्वचेष्टितं कालेन नादितीर्केण भगवान् विशदे हृदि प्रविष्ट कर्णरन्त्रेण स्वाणं भाव सरोरुहं दुनोति शमनं कृष्णः सलिलस्य यदा सरत्. सलिलस्य यदा सरत्. दुनोति शमलं कृष्णः सलिलस्य यदा शरत्. तौदात्मा पुरुष कृष्णपादमूलं न मुञ्चति मुक्त सर्व परिक्लेशः पान्तस्पसरणं यदा यदाहं यदुदादुमदो ब्रह्मण्ये देहारम्भास्त्य धातुभिः यदुच्चया हेतुना भवन्तो जानते यदा आसीत् यदुदरात् यत् उदरात् पद्मलोकसंस्थान लक्षणं या वाणिकं वै पुरुषः याता अवयविः पृथक् दावान् असौ यदि प्रोक्तः संस्थौ अवयवान् इव अजसृजति भूतानि भूतात्मा यदनुग्रहात् तत्र शय्येन तत्रूपं नाभिपत्न समुद्भवः स चापि यत्र पुरुषो यस्वस्थित्युद्भवाप्ययः आत्ममायां मायेश सेदे सर्वगुहाशयः पुरुष अवयवैर्लोहाः सबालः पूर्वकल्पिताः लोकैरमुष्य अवयवाः सबालर्यते सुषम यावन् कल्प विकल्प वा यदा कालो अनुमीयते बोधभव्य भवश्चप्त आयुर्माणं च यत् सतः कालस्य अनुगतिर्याद् लक्ष्यते अन्धे बृहत्यपि यावत्य कर्म कथयोः यादृशत्वज सत्तम यस्मिन् कर्म समावायो यदा येनोपगृह्यते गुणानां गुणिनां चैव परिणामम् अभिप्सतां भूपाताल खगुप्योम नक्षत्र भूपृतां
सरित समुद्रत्ति बाणम संभवश्चैदोगसां प्रमाणमंड प्रमाणम अंडकोशस्य बाह्य बाह्याभ्यंतर वेदतः महदं चाणुचरितम वर्णाश्रम विनिश्चयः युगानि युगमानं च धर्मो यश्च युगे युगे अवताराणि चरितम यदाश्चर्यतमं हरेः गृणाम साधारणो धर्मः स विशेषश्च यादृशः श्रेणीनां राजऋषीणां च धर्मः कृच्छ्रेषु जीवतां तत्पाणां परिसंख्यानां लक्षणं हेतु लक्षणं पुरुषाराधन विधिर्योगस्य आध्यात्मिकस्य च पुरुष आराधन विधिर्योग योगस्य आध्यात्मिकस्य च योगैश्वर्यं गतिर्लिङ्गपङ्कस्तु योगिनां वेदोपवेद धर्माणाम् इतिहास पुराणयोः संप्लवः सर्वभूतानां विक्रम प्रतिसंक्रमः यष्टाभूतस्य काम्यानां त्रिवर्गस्य च यो विधिः यश्चानुसायिनो सायिनां सर्गः पाखण्डस्य च सम्भवः आत्मनोबन्धमोक्षश्च व्यवस्थानं स्वरूपतः यदा आत्मतन्त्रो भगवान् विक्रीडत्या आत्ममायया प्रसज्य वा यदा मायाम् उदास्ते साक्षिवत् विभुः सर्वमेतश्च भगवन् पृच्छ्यते मे अणुपूर्वसः तत्पदार्थस्य उदाहर्तुं प्रपन्नाय महामुने अत्र प्रमाणं हि भवान् परमेष्टि यदा आत्मभूः परे चेह अनुतिष्ठन्ति पूर्वेषां पूर्वधिकृतं न मे असपपरायन्ति ब्रह्मन् अनशनातिमि पिबद अच्युत पीयूषम् अन्यत्र कुपितात् पुजात् सुदवाच स उपमन्त्रितो राज्ञा कदायामिति सत्पदेः ब्रह्मराधो वृषं प्रेदो विष्णुराधेन संसदि प्राहभागवदं नाम पुराणं ब्रह्म संविदं ब्रह्मणे भगवत्प्रोक्तं ब्रह्मकल्पे उपागते यद्यत् परीक्षित ऋषभः पाण्डूनाम् अनुपृच्छति आनुपूर्व्येन तत्सर्वम् आख्यातमुपचक्रमे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे प्रश्न विधि नाम अष्टमोऽध्यायः श्री नमः श्री नमः श्री नमः गोपिकार्जुन स्मरण गोविंद गोविंद जय जानिकांत स्मरण जय राम राम अदनवमोऽध्यायः श्रीशुकुवाच आत्ममायामृते राजन् परस्य अनुभवात्मनः न घटेतार्थ संबंधः स्वप्नद्रष्टुरिवाञ्छसा बहुरूप इवापादि मायया बहुरूपया रममाणे गुणस्वस्त्या ममाहमिति मन्यते यहि बाब महिम्नि स्पे परस्मिन् कालमाययोः रमेद कद सम्मोहस्त्यक्तोदास्ते तदोपयम् आत्मतत्त्वविशुद्ध्यर्थं यतः भगवान् कृतं ब्रह्मणे दर्शयन् रूपम् अव्यलेख व्रतात्रुतः स आदिदेव जगतां परो गुरुः स्मदिष्टमास्ताय शुश्रूक्षयैक्षत तां नात्यगच्छत् दृशमत्र सम्मतां प्रपञ्च निर्माण विधिर्यया भवेत् स चिन्तयन् त्वयक्षरम् अम्बस् उपाशृणोत् त्विर्गदितम् अशो विभुः स्पर्शेषु षोडशम् एकवंशम् यषोडशम् एकविंशम् निष्किञ्चनानां नृप यद्धनं विदुः निशम्य तत्वक्तृदृक्षया दिशो विलोक्य तत्रान्यत् अपश्यमाणः स्वदिष्टमास्ताद् विमृश्य तत्तिदं तपस्युपादिष्ट इवातते मनः दिव्यं सकर्षाप्तुम् अमोघदर्शनो जिदानिरात्मा विजितोपयेन्द्रियः अदप्य तस्माखिलोकतापणं तपस्तपीयं तपतां समाहितः तस्मै स्वलोकं भगवान् सपाचितः सन्दर्शयामास परं न यत्परं व्यवेद संक्लेश विमोह सात्वसं स्वदृष्टवद्भिर् विबुधिरभिष्टुदं प्रवर्तते यत्र रजस्तमस्तयोः सत्त्वं च मिश्रं न च कालविक्रमः मयत्र माया किमुदा परे हरेः अणुव्रता यत्र सुरार्चिताः श्यामावदाता शतपत्रलोचनः पिसङ्गवस्त्राः सुरुचिः सुपेशसः सर्वे चतुर्बाहव उन्मिषन्मणि प्रवेग निष्कावरणाः सुवर्चसः प्रबालवैद्युर्य मृणालवर्चसः परिस्फुरत्कुण्डल मौलिमालिनः प्राजिष्णुभिर्यं परितो विराजते रसत्पिमाणा बलिभिर्महात्मनां विद्योतमानः प्रमुतोत्तमात्युभिः स विद्युत् अप्राबलिभिर्यदा दमः श्रीरत्नरूपिणी उरुकाय पादयोः करोदिमानं बहुधा विभूतिभिः प्रेङ्गमश्रिताया कुसुमाकरानुगैः विहीयमाना प्रेङ्गं सदाया कुसुमाकरानुगैः विहीयमाना प्रियकर्म गायति
ततर्ष तत्रागिरसात्पदं पदिं श्रियपदिं यज्ञपदिं जगत्पदिं सुनन्तनन्त प्रबलार्हणादिभिः स्वपार्षदमुख्यैः परिसेवितं विभुं वृत्त्यप्रसादाभिमुखं त्रिगासपं प्रसन्न आसारुणलोचनाननं किरीटिनं कुण्डलिनं चतुर्भुजं पीताम्बरं वक्षसि लक्षितं श्रिया अत्यर्हणीयासनम् आस्थितं परम मृदम सदषोडश षोडश पंचशक्तिभिः युक्तं भगैः स्वैरद्रात्र चातुर्वैः स्वयेव ब्राह्मण्य रममाणमीश्वरं तत्र क्षणह्लाद परिप्लुतान्तरो ऋष्यत्तनु प्रेम बरः सुलोचनः अनाम पादाम्बुजमस्कविस्वशुक् यत् पारमहंस्येन पदादिकं यदे तं प्रीयमाणं समुपस्थितं तदा प्रजा विसर्गे निजशासनार्हणम् पपाशयिषत् स्मितशोचिषा गिरा प्रियं प्रियतमना करे स्पृशन् श्रीभगवानुवाच त्वयाहं स्वदोषितः सम्यक् वेदगर्भ सुदृक्षया चिरं हृदेन तपसा दुस्तोष कोडयोगिनां परम्परया वर्तन्ते वरेशं मापि वाञ्छितं ब्रह्मंशयः परिश्रामः पुंसः मद्दर्शनावधिः मनीषितानुपाव अयं मम लोकावलोकनं यत् वशोत्तिरगसित् जगत् परमं तपः प्रत्यादिष्टं मया तत्र त्वयि कर्म विमोहिते तवो मे हृदयं साक्षात् आत्माहं तपसो अनघ सृजामि तपसैवेदं रसामि तपसा पुनः बिभर्मि तपसा विश्वं वीर्यं मे दुश्चरं तपः ब्रह्मवाच भगवान् सर्वभूतानाम् अध्यक्ष अवस्थितो गुहां वेदस्य प्रतिरुत्तेन प्रज्ञानेन चिकीर्षितं तदा विनादमानस्य नादनादाय नादितं परावरे यदा रूपे जानीयन्ते तु अरूपिणः तदा विनादमानस्य नादनादाय नादितं परावरे यथा रूपे जानीयन्ते तु अरूपिणः यदा आत्ममाया योगेन नानाशक्त्युपब्रह्मितं विलम्बं विसृजन् कृष्णन् विप्रत आत्मनमात्मना गेडस्य अमोघ संकल्प वर्णाभिर्यदोर्नुदे तदा तद्विषयं देहि मनीषं मयि समाधव भगवच्छिक्षितम् अहं हरवाणी ह्यदन्त्रितः मेहमान प्रजा सर्गं वध्ययं यदनुग्रहात् यावत् सखा सख्युरिवेशते कृतः प्रजा विसर्ग विपचामि भोजनम् अविक्लवस्ते परिकर्मणि स्थितो मामे समुन्नत मधु अजमानिनः श्रीभगवानुवाच ज्ञानं परमगुह्यं सदश्लोकि भागवतम् श्रीभगवानुवाच ज्ञानं परमगुह्यं मे यत् विज्ञानसमन्वितं सरहस्यं तदङ्गं च गृहाण गदितं मया यावानहं यदा भावो यत्रूपगुणकर्मकः तदेव तत्त्वविज्ञानम् अस्तु ते मदनुग्रहात् अहम् एवासं एवाग्रे नान्यत् सदसत्परं पश्चादहं यदेतश्च यो अवशिष्येत सो अस्म्यहं हृदये अर्थं यत् प्रदीयेत न प्रदीयेत चात्मनि तत्वित्यादात्मनो मायां यदा आवासो यदा तमः यदा महान्ति बोधानि बोधिषु उच्चावचेष्वनु प्रविष्टान् अप्रविष्टानि तदा तेषु न देष्वहं एतावदेव जिज्ञासं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाप्याम् यत् स्यात् सर्वत्र सर्वदा एतन्मतं समादिष्ट परमेण समाधिना भगवान् कल्प विकल्पेषु न विमुह्यति कर्किचित् श्रीशुवाच सम्प्रदिश्यैवम् अजनो जनानां परमेष्ठिनं पश्यतस्तस्य तत्त्वरूपम् आत्मनो न्यरणधरिः अन्तर्हितेन्द्रियार्थाय हरये विहिताञ्जलिः सर्वबोधमय विश्वं ससज्जेतं स पूर्ववत् प्रजापतिर्धर्मपतिर्ये गता यमान् पत्रं प्रजानम् अन्विच्छन् आदिष्टत् स्वार्थकाम्यया तं नारद प्रियतमो रिक्तादानम् अनुव्रतः शुश्रूषमाणशीलेनः पृष्ठकेन तमेन च मायां विविदिशन् विष्णुर्मायशस्य महामुनिः महाबाहवदो राजन् पितरं पर्यदोषयत् दृष्टं निशाम्य पितरं लोकानां पितामहं देवर्षि परिव्यप्रच्छ भवान् यन्मानु पृच्छति तस्मा इदं बाहवदं पुराणं दशलक्षणं प्रोक्तं बहवदा प्राह प्रेतः पुत्राय बोधकृते नारद प्राह मुनिये सरस्वत्यास्तटे नृप ध्यायते ब्रह्म परमं व्यासाय अमित तेजसे यदुदाहं त्वया पृष्टो वैराजात् पुरुषादितं यदा आसीत् तत् उपाख्यास्ये प्रश्नान् अन्यांश्च कृष्णसः इति श्रीमद्भागवते महापुराणे पारमहंस्य संहितायां तृतीय स्कन्धे नवमोऽध्यायः श्रीहरे नमः गोपिका जीवनस्मरण गोविन्द गोविन्द अथ दशमोऽध्यायः
श्रीशुकोवाच अत्र सर्गविसर्गस्य स्थानं वर्षणमोदयः मन्वन्तरे ईशानगता निरोधमुक्तिराश्रयः रसमस्य विशुद्ध्यर्थं नवानामिह लक्षणं वर्णयन्ति महात्मनः सुदेनात्तेन च अञ्जसा बोधमात्रेन्द्रियधियाम जन्मकर्म सर्ग उदाहृतः ब्रह्मणो गुणवैषम्यात् विसर्ग पौरुषस्पृतः स्थितिर्वैकुण्ठविजयः पोषणं तदनुग्रहः मन्वन्तराणि सद्धर्म उदय कर्मवासनः अवताराणि चरितं हरिश्चास्य अनुवर्तिनां सदामेष कदा प्रोक्त नानाख्यानो बुभुर्मिताः निरोध अस्य अनुशयनम् आत्मनः सकशक्तिभिः मुक्तिहित्वा अन्यथा रूपं स्वरूपेण व्यवस्थितिः आभासश्च निरोधश्च यतश्च अत्यवसीयते स आशय परं ब्रह्म परमात्मेति शब्दते ये आध्यात्मिको अयं पुरुषः सो असु एव आदिदैविकः यस्तत्रोभयो विच्छेदः पुरुषो ह्यादिभौतिकः एकमेकतराभावे यथा न लभामहे त्रिदयं तत्र यो वेद स आत्मः स्वाश्रयाश्रयः पुरुष अन्तं विनिर्गत्य यदासौ न स विनिर्गतः आत्मना अयनम् अन्विच्छन् अभो आश्राक्षित् शुचिः दासो अवात्सित् स्वसृष्टासु सहस्र परिवत्सरान् तेन नारायणो नाम यदा वः पुरुषोद्भवाः द्रव्यं कर्म च कालश्च स्वभावजीव एव च यदनुग्रहः सन्ति न सन्ति यत् उपेक्षया एको नानात्मम् अन्विच्छन् योगतल्पात् समुत्थितः वीर्यभिरन्मयं देव मायया दर्शितत् त्रिधा अधिदैवम् अदा अध्यात्मम् अधिबोधमिति प्रभुः यदैकं पौरुषं वीर्यं त्रिधा विद्येत तच्छृणु अंध शरीर आकाशात् पुरुषस्य विचेष्टतः ओजसः बलं जज्ञे ततः प्राणो महानसुः अणुप्राणन्ति यं प्राणः प्राणन्तं सर्वजन्तुषु अपानन्ति नरदेवम् इवाग्नुगाः प्राणेन शिवदाश त्रिडन्तरा जायते प्रभोः पिबासुदो जक्षुतश्च प्रामुखं निरपित्यत मोदस्थालु निर्भिन्नं जिह्वा तत्रोपजायते ततो नानारसो जज्ञे जिह्वया यो अधिगम्यते विवक्षोर्मुखतो भौम्नो भक्ष्निर्वाक्य व्याहृतं तयोः जले वहितस्य सुचिरम निरोधः समचायते नासिके निर्वित्येदम दोदूयति नभस्वति तत्र वायुर्गन्धबहो ग्राणो नासि जिघृक्षतः यदा आत्मनि निरालोकम् आत्मानं च तदुक्षतः निर्भिन्ने चक्षुरिन्दस्य ज्योतिश्चक्षुर्गुणग्रहः बोध्यमानस्य जशिभिर् आत्मनस्य तज्जिघृक्षतः कर्णो च निरपित्येतां ऋषक्श्रोतम गुणग्रहः वस्तुनो मृदुकाठिन्यं लघुगुरुवोष्ण शीततां जक्षुक्षतस्त्वं निर्भिन्ना तस्यां रोममहीरुहः तत्र चान्दर्बहिर्वादस्त्वचा तत्र चान्दर्बहिर्वादस्त्वचा तप्तगुणव्रतः अस्तु रुरुहदुस्तस्य नानाकर्म चिकीर्षया दयोस्तुः बलमिन्द्रश्च आदानम् उभयाश्रयं कदिं जिगीषतः पादो रुरुहाते अभिकामिकां पात्यं यज्ञः स्वयं हव्यं कर्मभिः क्रियते नृभिः निर्विद्यतशिष्णोभिः प्रजानन्दामृतार्तिनः उपस्थ आसीत् कामानं प्रियं तत् उभयाश्रयं कुसचक्षोर्धातुमलं निर्विद्यत वैकुदं ततः पायुस्ततो मित्र उत्सर्ग उभयाश्रयः आशिषुप्सोः पुर्या नाभिद्वारम् अबाणतः तत्राबाणस्ततो मृत्युः पृथक्त्वम् उभयाश्रयम् आदित्योरन्नबाणानाम् आसन्ने कुक्ष्यन्त्रनाट्यः नत्यसमुद्रस्य तयोस्तुष्टिः पुष्टिस्तदाश्रये नाड्यः कुक्ष्यन्त्रनाट्यः नत्यसमुद्रस्य तयोस्तुष्टिः पुष्टिः तदाश्रये निदित्यासुर आत्ममायां हृदयं निरपित्यत तदो मनस्ततश्चन्द्रः संकल्प काम एव च तत्सर्वमांसरुधिरं मेदो मज्जा अस्ति धातवः भूमि अप्पु तेजोमयाः शब्दप्राणो व्योम अम्बु वायुभिः गुणात्मकानीन्द्रियाणि बोधादि प्रभवा गुणः मन सर्वविकारात्मा बुद्धिर्विज्ञानरूपिणी एतद् भगवतरूपं स्थूलं ते व्याहृतं मया मह्यादिभिश्च आवरणैर् अष्टभिर्बहिरावृतम् आदः परं सूक्ष्मतमम् अव्यक्तं निर्विशेषणम् अनादिमत्यनिधनं नित्यं वाङ्मनसः परम अमूनि भगवद्रूपे मया ते अणुवर्णिते रूपे अभिन्न गृह्णन्ति माया सृष्टे विपश्चितः स वाच्यवाचकतया भगवान् ब्रह्मरूपदृक्
नाम रूप क्रिया दत्ते सकर्मकम अकर्मक सकर्म अकर्मक परवः प्रजापतिं मनुं देवान् ऋषीन् पितृगणान् पृथक् चित्तचारण गन्धर्वान् विद्याधरान् असुर मुख्यकान्ने किन्नर अप्सरसो नाकान् सर्वान् किंपुरुष उरुकान् मातृ रक्ष पिशाचां च प्रेत भूत विनायकान् कुष्माण्ड उन्माद वेदालान् याददानान् ग्रहानपि अकान् मृगान् पशून् वृक्षान् गिरीन् नृप अकान् मृगान् पशून् वृक्षान् गिरीन् नृप सरीसृपान् त्रिविधा चतुर्विधा ये अन्ये जलस्थल नभोकसः कुशला कुशलामिश्रः कर्मणां कदयस्तिमाः सत्त्वं रजस्तमेति स्त्री निःस्रः सुरन्नृ नारकाः तत्राप्यैकैकशो राजन् विद्यन्ते कदयस्त्रिधा यदि यदि एकैकतरो अन्याभ्यां स्वभाव उपहन्यते स एव इदं जगत्तादा भगवान् धर्मरूपतृक् कृष्णादि स्थापयन् विश्वं दिव्यं नरसुरात्मभिः तदा कालक्तत्वात्मा यत् सृष्टम् इदमात्मनः सन्नियच्छति कालेन गणानीकम् इवानिलः इत्थं भावेन कथितो भगवान् भगवत्तमः इत्थं भावेन हि परं द्रष्टुमास्कन्ति सूरयः नास्य कर्मणि जन्मादौ परस्य अनुविधीयते प्रतिषेधार्थं मायया आरोपितं हि तत् अयं तु ब्रह्मणः कल्पः सविकल्प विगत उदाहृतः विधि साधारण यत्र सर्गाः प्राकृत वैकृताः परिमाणं च कालस्य कल्पलक्षण विग्रहं यदा पुरस्तात् व्याख्यास्ये पात्मं कल्पमदो शृणुवाच यदा हनो भवान् सूत सत्ता बाहुतोत्तमः चचार तीर्थानि भुवस्त्यक्त्वा बन्तुन सुदुश्चचान् कोत्र कौशार वेस्तस्य संवादो अध्यात्म संस्थितः यत्पास भगवस्तस्मै पृष्ठस्तत्त्वम् उवाचः ब्रूहिणस्तदिदं सौम्य विदुरस्य विचेषितम् बन्धुत्यागनिमित्तं च तदेव आहतवान् पुनः सुदुवाच राज्ञा परीक्षिता पृष्टो यदो यत् अवोचन् महामुनिः तत्त्व अभिदास्ये शृणुत राज्ञा प्रश्नानुसारतः इति श्रीमद्भागवते महापुराणे वैयासिकमष्टदशसहस्रं पारमहंस्यां संहितायां तृतीयस्कन्धे पुरुषसंस्थानवर्णनं नाम दशमोऽध्यायः इति तृतीयस्कन्धसमाप्तः हरिः ओं तत्सत् श्री हरे नमः श्री हरे नमः गोविगार्जुनस्मरन् गोविन्द गोविन्द जय जानकान्तस्मरन् जय जय राम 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 इतोட வந்து ரெண்டாவது ஸ்கந்தம் பூர்த்தி அடையுது சீதாபதி ராம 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 ராம் ராம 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 ராம் நம்ம ஏற்கனவே சொல்லியிருக்கோம் ஆடம்பரமாக பண்ணல சிம்பிளாக தான் பண்ணுறோம் ஏன்னா இந்த போர் சமாதானம் பெற வேண்டும் போர் வந்து நிறுத்தப்படணும் என்பதற்காக உலக நாடுகள் சமாதானம் அடையணுன்றதுக்காக தான் நம்ம இந்த சப்தாகம் ஏற்பாடு பண்ணியிருக்கோம் சப்தாகம்னு சொல்ல முடியாது முடிஞ்ச வரைக்கும் ஒரு நாள் எவ்வளோ படிக்க முடியுமோ அவ்வளோ படிக்கிறோம் அவ்வளோதான் அதனால் இது சிம்பிளாக தான் செய்கிறோம் இப்போ அவசர காலத்துக்காக இப்போ பாராயணம் பண்ணுறோம் அதனால சிம்பிளாக செய்கிறோம் நல்லா பண்ணணும்னா பண்ணலாம் அதுக்கு பகவானுடைய அனுகிரகம் என்னைக்கு கிடைக்குதோ அன்னைக்கு நல்லா அமக்கலமாக பண்ணலாம் இப்போது பாகவத பாராயணம் பண்ணணும் உலக நன்மைக்காக அதுதான் பண்ணுறோம் சரி ஓகே சீதாபதி ராம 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 ராம் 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 இப்போ மூணாவது ஸ்கந்தம் முதலத்தையும் பாராயணம் பண்ணலாம் ஸ்ரீ ஹரி நம ஸ்ரீ ஹரி நம ஸ்ரீ ஹரி நம கோபிகார்ஜுனஸ்ம கோவிந்த கோவிந்த நமோ நமः ஓம் தத்சத் ஓம் நமோ பகவதே வாசுதேவாய ஸ்ரீமத் பாகவத மகாபுராணம் திருதிய ஸ்கந்தः அத பிரதமோத்தியாயः ரொம்ப ஃபாஸ்ட்டாக படிக்கணும் சரி ஓகே பார்க்கலாம் முடிஞ்ச வரைக்கும் பொதுவாக படிக்க தான் பார்க்குறேன் படிக்கலாம் श्री सुगवाच एवं एतत् पुरा पृष्टो मैत्रेयो भगवान् किल शत्रावणं प्रविष्टेन त्यक्त्वा स्वगृहमृत्युमत् यत्वा अयम् अन्तर्गत्वा भगवान् अखिलेश्वरः पौरवेन्द्रगृहं हित्वा प्रविवेश आत्मसात्कृतं राजोवाच कुत्र शत्रुर्भगवता मैत्रेयेण स संगमः कदा वाचः संवाद एतत्वर्णयेन प्रभो न ह्यल्पार्थोदयस्तस्य विदुरस्य अमरात्मनः तस्मिन् प्रविवर्यसि प्रश्नः साधु वादोपब्रह्मितः सोदवाच स एवं ऋषिवर्यो अयं पृष्ठोपराज्ञा परीक्षिता प्रत्याहतं सुबहुवित् प्रीतात्मा श्रूयतामिति श्रीशुकोवाच यदा तु राजा
स्वसुधान असाधुन पुष्टन अधर्मेण विनष्ट दृष्टि प्रादुर्यवष्टस्य सुधान विपन्तुन प्रवेश्य लाक्षा भवने तथा यदा सभायां गुरुदेव देव्यः केशाभिमर्शं सुतकर्म गर्ह्यं न वारयामास नृपः शुश्रूषायाः न वारयामास नृपः स्नुषायाः स्वाश्रय हरन्त्या कुचकुङ्कुमाणि चोदयत्वधर्मेण यतस्य साधोत् सत्यापलम्बस्य बनागतस्य न याचद अदात् समयेन दायम् अथ तमो जुषाणो यत् अजातशत्रोः यदा च वार्तप्रहित सभायां जगद्गुरुर्याणि जगाद कृष्णः न दानि पंसम् अमृताय नानि राजो रिमेने क्षतपुण्यलेशः यदोपहूतो भगवान् प्रविष्टः मन्त्राय पृष्ठखेलपूर्वजेन अदाह तन्मन्त्रदृशां वरीयान् यन्मन्त्रिणो वैदुरिकं वदन्ति अजातशत्रो प्रतीयश्च दायं तितिक्षत दुर्विषगं दभागः सहानुज यत्र विघोतराहिः स्वसन् रुषा यत् पमलं बिभेषि पात्रंस्तु देव भगवान् मुकुन्तः गृहीतवान् स श्रीदेव देवः आस्ते स्वभृत्यं यदि देव देवो विनिज्यता शेषन्तु देव देवः स एष दोष पुरुषत्पीठास्ते गृहान् प्रविष्टो यम अपत्यमत्या कृष्णासि कृष्णात् विमुखो यदस्त्रिः त्यजास्पसैवं कुलहौषलाय युत्येषवांस्तत्र सुयोधनेन प्रवृत्तकोपस्फुरितादरेण असत्कृत सत्य स्पृहणीयशीलः सत्ता सकर्णाणि च सौबलेन येन मत्रोपजुहाव जिह्वं दास्या सुदम यत् बलिनैव पुष्टः तस्मिन् प्रदीप परकृत्य आस्ते निर्वास्य दामासु पुरास्पसानः स इत्थमत्युल्पण कर्णबाणिः भ्रातुः पुरो मर्मसु दाडितो अपि स्वयं दणत्वारि निधाय मायां कलव्यदो अयादुर्माणयानः स निर्गत गौरव पुण्यलप्तः कजाक्पजातीर्थ पदानि अन्व क्रमत्व पुण्य चिकित्सरोव्यां स्वदिष्ण्यदो ज्ञानि सहस्रमूर्तिः पुरेषु पुण्योपवनात्रिकुञ्जेषु अभङ्गद्वयेषु सरित्सरत्सु अनन्तलिङ्गैः समलङ्कृतेषु चचारतित्ता यदनेष्वनन्द्यः कां पर्यटन्वेत्य विपिक्तवृत्तिः सदा प्लुदो अधशयनो अवधूतः अलक्षितस्वैरवधूतवेषो वृतानि चेरे हरिदोषणानि यत्तं रजन् भारतमेव वर्षं कालेन यावत् गतवान् प्रभासं तावच्चशास शिथिमेघचक्रां जयघातपत्रम् अजितेन पत्तः तत्राद शुश्राप सुहृत्विनष्टिं वनं यदावेण जपाग्नि संशयं संस्पर्तया दग्धम् अदानुशोचन् सरस्वतीं प्रत्यघियाय तूष्णीं तस्यां त्रिदस्योसनसो मनश्च मृदुर् अदाग्नेरसितस्य वायोः तीर्थं सदासस्य गवां गुहस्य यच्छात्तदेवस्य स आशिषेवे अन्यानि च त्यजदेव देवैः कृतानि दानायतनानि विष्णुः प्रत्यङ्गमुख्यङ्गितबन्दिराणि यद्दर्शनात् कृष्णम् अनुस्मरन्ति तदस्तु अधिव्रज्य सुराष्ट्रवृत्तं सौवीरभत्स्यान् ऊर्जाङ्गलांश्च आडिनं तावत् यमुनामुपेत्य तत्रोत्तमं बाहवदं ततर्ष स वासुदेवानुचरं प्रशान्तं बृहस्पते प्राकृतनयं प्रदीतम् आलिङ्क्य गाढं प्रणयेन तत्रं स्वाणमपृच्छत् भगवत्प्रजानां कच्चित् पुराणो पुरुषो स्वर्णाप्य पद्मानुवृत्त्यः किलावतीर्णौ आसाद पूर्व्या कुशलं विदाय कृतक्षणो कुशलं सौरगेः कच्चित् गुरुनाम परमसुहृन्नो वामस आस्ते सुगमङ्गशौरिः यो वै ससृणां पितृवत्तदादि वरान् वदान्यो वरदर्पणेन कश्चित् वरुदाधिपतिर् यदूनाम प्रत्युम्न आस्ते सुगमङ्गशुभीरः यं रुक्मिणी भगवद अभिलेभे आराध्य विप्रान् स्मरमादि सर्गे कच्चित् सुगम सात्पदवृष्टिभोज दासार्कगाणम् अधिपस आस्ते यमप्यसिञ्जत् शतपत्रनेत्रो नृपासनाशां परिहत्य दूरात् कच्चित् हरे सौम्य सुतृक्ष आस्त्याक्रणे रतिनाम साधु साम्बः असोदयं जाम्बवती व्रताट्या देवं गुहं यो अंबिकया धृतो अक्रे क्षेमं स कश्चित् युयुतान् अस्ते य फाल्गुणाल् लप्तधनुर्रहस्य लेभाञ्जसा अदोक्षज सेवयैव कदिं तदीयां यदिभिर्दुरापां कच्चित् बुधः स्वस्त्यनमेव आस्ते सबल्कपुत्र भगवत्प्रपन्नः य कृष्णपादाङ्कितमार्गपांसुषु अचेष्टद प्रेम विभिन्नधैर्यः कच्चित् शिवं देवकपोचपुत्र्या विष्णुप्रजाया इव देवमाधुः या वै स्वकल्पेन तथा देवं त्रयीर् यथा व्यक्तिविधानमर्थम् अपिस्वित् आस्ते भगवान् सुगं वो या सात्पदं कामदुगो
अनिरुद्धः यमामनन्ति स्मः सप्तयोनिम मनोमयम सत्त्वतुरीय तत्त्वम् अभिस्वित्तन्यच्च निजात्मदैवम् अनन्यवृत्त्या समणव्रताये हृदीग सत्यात्मच चारुदेशन गदादय स्वस्ति चरन्ति सौम्य अभिस्वदोर्प्यम विजयाच्युताप्यम धर्मेण धर्म परिपादि सेतुम दुर्योधन अदप्यत यत्सभायाम साम्राज्य लक्ष्म्या विजयानुवृत्त्या किंवा कृता अगेषु अहमत्यमर्षि भीम अहिवत् दीर्घतमम व्यमुञ्चत् यस्यांग्रिपादम रणपूर्ण सेहे मार्गम कदा यश्चरदो विचित्रम कच्चित् यशोदा अदयोधबाणम गांडीव धन्वोपरधारि रास्ते अलक्षितो यच्चरकोडकोडो माया गिरदो गिरिशस्तु दोषं यमौ उदस्वित्तनयो धनयो प्रदायः वार्तेर्वदं लक्ष्मीवीर अक्षिणीव रेमाद उत्तम बृते स्वरिक्तम परात् सुवर्णाभिव वज्रीवक्त्रात् अहो प्रदाभि त्रियदे अर्भगार्ते राजर्षि वद्येन विनापि यद्येन यस्तेक वीरो अधिरथो जिक्ये तणत्यदिह खगुपश्चतस्रः सौम्याण सोचे तमद प्रदंतम भ्रातृ फलेदाय विदुत्रहेयः निर्यापितयेन सुहृत स्वपद्यम अहम स्वपुत्राण समणव्रतेन सोहम हरिर्मत्य विडम्पनेन दृशो नृणां चालयदो विदादुः आन्योपलक्ष्य पदवीं प्रमादा प्रसादात् चरामि पश्यन् गदविस्मयात्र नूनं प्रमाणं त्रिमदोत्पदानां महिं मुहुश्चालयतां चमुपिः पदात् प्रवन्नात् जिहिर्षयेषु वदात् प्रवन्नात् जिहिर्षयेषु अप्युपैक्षदाहं भगवान् कुरूणाम् आजस्य जन्मोत्पदनाशनाय कर्मण्यहर्तु ग्रहणाय पुंसाम् अन्वन्यदा को अर्हति देहयोगम परो गुणानाम् उद कर्मतन्त्रम तस्यः प्रवन्नाखिललोकपाणम् अपस्थितानाम् अनुशासनेस्ते अर्थाय जातस्य यतुष्वचस्य वार्तां सखे कीर्तयतीर्थकीर्तेः श्री हरे नमः श्री हरे नमः श्री हरे नमः श्रीमद्वाहुदेव महापुराण पारमहंस्यामिदं तृतीय स्कंदे विदुरोत्तव संवादे प्रथमाध्यायः श्री हरे नमः श्री हरे नमः श्री हरे नमः गोपिका जोनस्मरण गोविंद गोविंद जय जानकांत स्मरण जय जय राम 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 अद तृतीय अध्यायः श्री सुवाच इति बाहवद पृष्ठः शत्रावार्तां प्रियाश्रयां प्रतिवक्तुं न च उत्सेह औत्कण्ड्यास्मार्देश्वरः य पञ्चहायनो मात्रा प्रातराशाय याचितः तन्नैच्छत् रसयन् यस्य सवर्यां बाललीलया सकदं सेवया तस्य कालेन जलसंकतः पृष्ठवार्तं प्रतिब्रूयात् भर्तुः पादौ अनुस्मरन् स मुहूर्तम् अबुतुष्टिं कृष्णाङ्ग्रि सुतया वृषं तीव्रेण भक्तियोगेन निमग्न साधु निर्गतः पुलकोद्भिन्न सर्वाङ्गः मुञ्चन्मेल तृषासचः पूर्णात् लक्षितस्तेन स्नेह प्रसर संप्लुतः सनकिर्भगवान् लोकान् नृलोकं पुनरागतः विमृज्य नेत्रे विद्रम प्रत्याह उत्स्मयन् उत्तवाच कृष्णत्युमनि निम्लोचे गिर्नेष्वाजकरेण किं नः कुशलम ब्रूयाम कदश्रीषु गृहेष्वहं दुर्भगो बदलोहोऽयं यदवो नितरामपि ये संवसन्तो न विदुः हरिं मीना इवोडवम् इंगितक्ष पुरुप्रौढा एकारामश्च सात्वतः सात्वतं ऋषभं सर्वे बोधवासम् अमंसत देवस्य माया स्पृष्टा ये चान्यत् असदाश्रिताः भ्राम्यते दीर्घ तत्वाक्यः आत्मन्युक्तात्मनो हरो प्रदर्श्य तप्त तपसाम् अवितप्त दृशां मन्त्रणाम् आदायन्तरं दात्यस्तु स्वबिम्बम लोकलोचनम् यत्मत्यलीलोपयुगमस्वयोग माया बलं दर्शयदा गृहीतम विस्मापनं स्वस्य च सौभगत्तेः परम पदम भूषण भूषणांगम यद्धर्म सूनोर्बद राजसूह्य निरीक्ष्य तृक् स्वस्त्यैनम त्रिलोकः हास्येन चात्यः कदम विदातुर्वाक् श्रुतौ कौशलमित्यमन्यद यस्यानुरागप्लुतः हासरास लीलावलोह प्रतिलप्तमानः रजस्वयो दृग्भिरनुप्रवृत्त त्रयो अवदस्तुः किल कृत्यशेषाः स्वशान्तरूपेषु इतरैः स्वरूपैरप्यत्यमानेषु अनुकम्पितात्मा परावरेषु महदंसयुक्तो शजो अभिजातो भगवान् यदाग्निः मां गेदयत्येतत् अजस्य जन्म विडम्पणं यत् वसुदेवगेः गजे च वासु हरिभयादिपस्वयं पुरात् व्यपात्सित् यत् अनन्तवीर्यः तृणोति चेद स्मरतो ममैतत् यदा पावदौ अभिवन्त्य पित्रोः
तादंब कंसात उरसंकितानां प्रसीदतं जो अकद निष्कृति नाम कोवा अमुष्यांग्री सरोजरे नमः स्पत्तमीशीत पुमान् विजिक्रन् यो विस्फुरद् भ्रू विडपेन भूमिर्भारं कृतान्तेन तिरश्चकार दृष्टा भवद्भिर्ननु राजसूये चैत्यस्य कृष्णं त्रिशतो अभिसिद्धिः यां योगिनः संस्पृहयन्ति सम्यक् योगेन हस्तद्विरहं सहेद तदेव चान्ये नरलोकवीरा या आहवे कृष्णं मुखारविन्दं नेत्रैः पिबन्तो नयनाभिरामं पार्थस्त्रबोध पदमापुरस्य स्वयं स्वयं तु साम्यादिशयस्त्रयदेशः स्वराज्यलक्ष्म्यात् समस्तकामः बलिं हरद्भिश्चरणोहपाणिः किरीटकोट्यडित पादपीठः तस्य कैङ्गर्यमलं प्रदान्नो विक्लापयत्यङ्ग यदुक्रसेनम दृष्टनिषन्नम परमेष्टिदृष्ट्ये न्यबोधयद्देव निदारयेदि अहो पकीयं स्तनकालकूटम जिगांसया अवायत् अप्यसात्ति देवे गतिं दातुर्युचितं ततोऽन्यं खम्बा दयालं शरणं व्रजेम अहो पकीयं स्तनकालकूटं जिगांसया अवायत् अप्यसात्ति देवे गतिं दातुर्युचितं ततोऽन्यं खम्बा दयालं शरणं व्रजेम शरणं व्रजेम मन्य शरणं बाहुदास्त्रय देशे संरंभ मार्काविनिविष्ट चित्तान जय संजगे अचक्षत दाक्षपुत्रम हमसे सुनापायुधम आपदंतम वसुदेवस्य देवक्यं जादव भोजंत्रपंतने चिकीर्षु भगवान अस्क्यः समजेन अभियाचितः पदोनंद व्रजकृतः पित्र कंसात् विभिप्यत एकादश समास्तत्र मुकुला ऊढचिः सबल अस्वसत् वर्ध वत्सभिर्वत्सांश्चारयन् व्यहरत् विभुः यमुनोपवने कुजत् ध्वजसङ्कुल संकुलदाङ्ग्रिपे ओमालिन्दश्रयंश्चेष्टां प्रेक्षणीयं रजोगसां रुदन्निव हसन् मुक्त बालसिंहावलोकनः स एव गोदनं लक्ष्म्यः निकेतं सितगोपुरुषं चारयन् अनुगान् कोपान् रणत्वेन अनिरमत् प्रयुक्तनुभोजराजेन मायिनः कामरूपिणः लीलया गणदत्तांस्तान् बालक्रीडनकानिव विपन्नान् कृषपाणेन निगृह्य भुजगाधिपम् उत्थाप्य अपायत् गावस्तत्तोयं प्रकृतिस्थितम् अयाजयत् गोसवेन वो वराजं त्यजोत्तमः वित्तस्य चोरपारस्य चिकीर्षन् सत्ययं विभुः हर्षदेन्द्रे वजः कोपात् भक्तमाणे आदिविक्फलः गोत्रलीलादपत्रेण त्रादो वत्रोणकृष्णदा सरच्च शिखरैर्वृष्टं माणयन् रजनीमुखं गायन् खलपदं रेमे स्त्रीणां मण्डलमण्टनः श्रीहरे नमः श्री नमः गोपिका जीवनस्मरण गोविंद गोविंद अथ तृतीयोऽध्यायः उतवाच फलसाहत्य परं स्वपित्रोः चिकीर्षया सं परदेव संयुतः निपात्य तृङ्गात्रिभु यूतनादम हयं निपात्य तुङ्गात्रिभु यूतनादम हदम व्यकर्षत् व्यसुमोजसोर्व्यां शान्तिपणे सकृत्प्रोक्तं ब्रह्मादित्य सविस्तरम तस्मै प्रातः परं पुत्रं मृदम पंचजनोदरात् समाहुता भीष्मक कन्यया ये श्रिय सवर्णेन बुभूषयैषां गान्धर्व विद्यामृषदम स्वपाकम जह्रे पदं मूर्ध्नि तदत्सुपर्णः अहुत्पदम् अवित्तनसौ तमित्वा स्वयंवरे नाग्नजितिं बुवाह तद्भक्तमानान्नभि मृत्यदो अज्ञाजग्ने अक्षत शस्त्रैः प्रियं प्रभुर्काम्य इव प्रियाय विदुत्सराच्यत् त्युदरं यदत्ते वज्रयात्रपत्तं सगणोः रुद्रशान्तः क्रीडामृगो नूनमयं वधूनां सुदं हृदयकं वपुषा ग्रसन्तं दृष्ट्वा सुनाभोन्मदितं दरिद्र्याम् आमद्रजस्तत्तनयाय शेषं तत्त्वा ततन्तुपुरमाविवेश तत्र हतास्तां नरदेवकन्याः कुजेन दृष्ट्वा हरिमात्तबन्तुम् उत्थाय सत्यो चक्रुः प्रहर्षं क्रीडानुरागः प्रहितावलोकैः आसमुहूर्त एकस्मिन् अनाकारेषु योषितं सविदं चक्रुहे पाणिना अनुरूपः स्ममायः दासु अवत्यान् अजनयत् आत्मतुल्यानि सर्वतः यः कस्यां दशदशः प्रकृतिर्विभूषया कालमागतं साल्वादीन् अनिकैः रुद्धतपुरम् अजय गणत् स्वयं दिव्यं स्वपुंसं तेज आदिशत् संवरं त्रिविधं बाणम्
मुरं बलबलं येव च अन्यं सतन्दवक्त्रादीन् अवदित् कंश्च खादयत् अददे प्रात्रपुत्राणां पक्षयोः पतितान् ध्रुवान् शशालभू कुरुक्षेत्रम् येषाम् आपदतां बलैः स कर्णदुत्सासन सौबलानां कुमन्त्रवाक्येन हतश्रियायुषं सुयोधनं सानचरं शयानं भक्नोर्भुन्व्यां न दनन्त पश्यन् कियान् भुवो अयं शविदोर्बारो यत्रो न भीष्मार्जुन भीममूलैः अष्टात साक्षिनिको मदंसैरास्ते बलं दुर्विषकं यदूनां विदो यदेषां भवदा विवादो मत्वामदाताम्र विलोचनानां नैषां वधोपायानदो अन्यो मयुत्यते अन्त तदते स्वयं स्म एवं संचिन्त्य भगवान् स्वराज्यस्थाप्य धर्मजम् अन्तयामास सुहृदः साधनं आत्मदर्शयन् उत्तरायं ततः पूर्ववंशः सातु साधु अभिमन्युना सवै संचिन्नः पुनर्भगवदा ततः अयाजयत् धर्मसुतम् अश्वमेधे स्त्रिभिर्विभुः स्वाभिष्मामणिजै रक्षन् रेमे कृष्णमणव्रतः भगवान् अभि विश्वात्मा लोकवेद पदानुकः कामान् शिशेवे त्वावर्द्यम् असक्त सांख्यमास्थितः स्निग्धस्मिता अवलोकेन वाचा पीयूषकल्पया चरित्रेण अनपत्येन श्रीनिकेतेन चात्मना इमं लोकम् अमुं चैव रमयन् सुतरां यदुन् रेम क्षणतया स्त्रीक्षण सौहृदः तस्य एवं रममाणस्य संवत्सरगणन् बहुन् रमेदेषु योगेषु विरागः समय जायते दैवादीनेषु कामेषु दैवादीनः स्वयं पुमान् क्व विसंवेद योगेनः योगेश्वरमनुव्रतः पुर्यं कदाचित् क्रीडद्भिः यदुभोज कुमारगैः क्व विदामणय सेबुः भगवन्मदगोपिताः अदकदिपैर्मासैः वृष्टिभोज अन्धकातयः ययोत्प्रभासं संवृष्टा अदे देवविमोहिताः तत्र स्नात्वा पृथुन् देवान् ऋषींश्चैव तदम्बसा तर्पयित्वाद विप्रेभ्यः गावो बहुगुणा ततुः हिरण्यं रजतं शय्यां वासंश्च अजिनकम्पलान् यानं रदान् इवान् कन्या हरम वृत्तिकरीमपि अन्नं चोर रसं देव्य तत्त्वा भगवदर्पणं वो विप्राप्ता आसपः सूराः प्रणेमुर्भुवि मूर्तभिः श्री हरे नमः शर्मश्री नमः गोपिकार्जुन स्मरण गोविंद गोविंद जादी मा சாப்பிட்ட தூக்கம் அப்படியே தூக்கம் வர மாதிரி கொஞ்சம் அதிகமாக சாப்பிட்டதுனால சரி அத சதுர்த்தாத்தியாயः உத்தவாச்ச அது ததனுज्ञादा भक्त्वा पित्वा च वारणिं तया विप्रंसतज्ञान तरुदुरुक्तिर्मर्मं पस्पृशुः तेषां मैरेयदोषेण विषमीकृतचेदसां निम्लोचति रवावासित्ववेणुनां विवर्तनं भगवान् स्वात्ममायाया गतिं ताम् अवलोक्य सः सरस्वतीमुपस्पृश्य वृक्षमूलमुपाविशत् अहं चोक्तो भगवता प्रपन्नार्तिहरेणः पदरिं त्वं प्रयाहीति स्वकुलं सञ्जिघर्षुणा अदापि तदभिप्रेतं जानन् अहम् अरिन्तम पृष्ठदा अन्वगमं कर्तुः पादविश्लेषणाक्षमः अत्राक्षम् एकमासेन विचिन्वन् तैदं पदिम् अत्राक्षम् एकमासेन विचिन्वन् तैदं पदिम् श्रीनिकेतं सरस्वत्यं कृतिकेतम् अकेतनं श्यामापदातं विरजं च सन्तारणलोचनं द्वर्भिर्चतुर्भिर्विदितं पेदकौ संपरेण च वाम ऊरौ अधिश्रित्य दक्षिणाङ्ग्रि सरोरुहम् अपार्षित अश्वत्थमकृशं त्यक्तपिप्पलम् अपार्षित अश्वत्थमकृशं त्यक्तपिप्पलम् तस्मिन् महाभागवत त्वैपायन सुहृत्सखा लोकानानि चरन् सिद्ध आससाद यदृच्छया तस्यानुरक्तस्य मुनिर्मुखन्तः प्रमोदभावानतकन्तरस्य आशुन्पदो माम् अनुरागहास समीक्षया विश्रमयन्नुवाच श्री भगवानुवाच वेदाहमन्तर्मनसि स्थितं ते तथामि तत्तत् ध्रुवापमन्यैः सत्रे पुरा विश्वसृजां वसूनां मत्सिद्धिकामेन वसोत्वयेष्टः स एष साधो चरमो भवानम् आसादितस्ते मदनुग्रहो यत् जन्मं त्रिलोकान् रघवुत्सृजन्तं दृश्य तदृष्वान् विशदानुवृत्त्या पुरा मया प्रोक्तमचाय नाप्ये पद्मे निषन्नाय ममादिसर्गे ज्ञानं परमन्महिमावपासं यत्सूरयो भागवतं वदन्ति इत्यातुर्दोक्तः परमस्य पुंसः प्रदक्षिणानुग्रहभाजनोऽहं स्नेहोत्तरं स्खलिताक्षरस्तं मुञ्चन् शुच प्राञ्जल अपभाषे कोन् विशदे पात सरोज भाजाम सुदुर्लभात्येषु चतुष्पभिः तदापि नाहं प्रवृणोमि भूमेन प्रपत्पदाम्बोज निषेवणोत्सुकः
हर्मण्यनेकस्य भवो अपपस्थिते दुःखाश्रयो आधारे भयात् पलायनम् आलात्मनो यत् प्रमदायुधाश्रयः स्वात्मन्त्रदे गित्यति विदीर्पितामिह मन्त्रेषु माम्बा उपहोय यत्त्वम् अकुण्ठिताखण्ड सदात्मबोधः प्रत्य प्रभवमुक्त इव अप्रमत्तस्तन्नो मनो मोहयदीव देव ज्ञानं परं स्वात्मरः प्रकाशं प्रवाचकस्मै भगवान् समक्रम अभिक्षमं नो ग्रहणाय भर्ताञ्जसा यत् वृजनं तरेम इत्यावेदितहार्ताय मह्यं च भगवान् पर आदिदेश अरविन्दाक्ष आत्मन परमां स्थितिं स एवं आराधित पादतीर्थात् अधीत तत्त्वात्म विबोध मार्गः प्रणम्य पाद परिवृत्य देवम् इहागतो अहं निरहा दुरात्मा सोऽहं तत्तक्षणाह्लाद वियोगार्तियुध प्रभो अमिष्यत इदं तस्य बदर्याश्रममण्डलं तद् यत्र नारायणो देवो नरश्च भगवान् ऋषिः हृदयतीव्रं तपोदीर्घं देवादि लोकपावनौ श्रीशुगोवाच वित्तत्वात् उपाकर्ण्य सुहृतामदुत्सहं वदम ज्ञानेनाश्रमयत् क्षत्ता सोगमुत्पदितं बुधः सदं महाबाहवदं रजन्तं गौरवशभः यशंवत् अप्यदत्तेदं मुख्यं कृष्णपरिग्रहे पितृवाच ज्ञानं परं स्वात्मरः प्रकाशं यदा योगेश्वर ईश्वरस्ते रक्तं भवान् अर्हति यत्ति विष्णोः वृत्त्या स्ववृत्त्यात् कृतश्चरन्ति उत्तुवाच अणुदे तत्त्वसम्राट्य ऋषिकौशारवो अन्तिमे साक्षात् भगवदा आदिष्टो मर्त्यलोकं जिहासत शेषुगोवाच इति सह विदुरेण विश्वमूर्ते गुणकथया सुतया प्लाविदोरतापः इति सह विदुरेण विश्वमूर्तेः गुणकथया सुतया प्लाविदोरतापः क्षणमिव पुरणे यमस्वसुस्तां समुषित औपगविर्निशां तदो अगात् राजवाच निधनम् उपगतेषु वृष्टिभोजेषु आदिरथ यूदपेषु मुख्यः सदु कथम् अवशिष्ट उत्तमो यत् हरिरपि तत्यजत् आकृतिं त्रयदीशः श्रीशुगोवाच ब्रह्म सापपदेशेन कालेन अमोघवाञ्छितः संहृत्य स्वकलं नूनमत्यक्षदेहम् अचिन्तयत् अस्मात् लोकात् उपरते मयि ज्ञानम् अदाश्रयम् अर्ह्यत्युत्तम एव अर्थः सम्प्रत्यात्मपदं परः न उत्तम अन्वपि मन्यो यद्गुणैर्न अर्थित प्रभुः अदो मत्पयुनम् लोकं ग्राहयन्नेह दृष्टदु एवं त्रिलोकगुरुणा सन्दिष्ट शब्दयोनिना बदर्याश्रमम् आसाद्य हरिमेजे समाधिना विदुरो अभ्युत्तवात् श्रुत्वा कृष्णस्य परमात्मनः दृढयोपात्तदेहस्य कर्माणि श्लाघितानि च देहन्यासं च तस्यैवं धीराणां धैर्यवर्तनम् अन्येषां दुष्करतरं पशूनां विप्लवात्मनाम् आत्मनं च गुरुश्रेष्ठ कृष्णेन मनसेक्षितं जायन् गदे बाहवदे रुरोध प्रेम विह्वलः कालिन्त्य कदिपि सिद्ध आहोभिर्भरदर्शभः प्रापत्य दस्तसरितम यत्र मित्रा सुधो मुनिः श्री हरे नमः शरण नमः गोपिका चिवनस्मरण गोविंद गोविंद अथ पंचमाध्यायः श्रीशुगोवाच त्वारितृणत्या ऋषभकुरूणां मैत्रेयमासीनम् अगाधबोधं सप्तवसुत्याच्युत भावसुत्तः पप्रच्छ सौशील्यगुणाभितृप्तः पितृवाच सुगानि कर्माणि करोति लोको नदे सुखं वाञ्छत् उपारमं वा विन्तेत भूयस्तद एव दुःखं यतत्र युक्तं भगवान् वदेन्नः जनस्य कृष्णात् विमुखस्य दैवात् अधर्मशीलस्य सुदुःखितस्य अनुग्रहायेह चरन्ति नूनं बोधानि भव्यानि जनार्दनस्य तत्साधुवर्यादिश वत्मसंनः सम्रादित भगवान् येन पुंसाम हृदि स्थितो यच्छति भक्तिबोधे ज्ञानं सतत्वादिकमं पुराणं हरोधि कर्माणि कृतावतारो याञ्जात्पतन्त्रो यदि स्थितो यच्छति भक्तिबोधे ज्ञानं सतत्वादिकमं पुराणं हरोधि कर्माणि कृतावतारः यान्यात्मतन्त्रो भगवंस्त्रयदेशः यदा ससज्जाक्र इदं निरीहः संस्थाप्य वृत्तिं जगतो विदत्ते यदा पुनस्ते क इदं विनिवेश्य सेदे गुहायं स निवृत्तिवृत्तिः योगेश्वरादीश्वर योग एतत् अनुप्रविष्ट बहुधा यदा आसीत् क्रीडन् विदत्ते त्रिजगौ स्वराणां क्षेमाय कर्मण्य अवतार भेदैः मनो न तृप्यत्यपि शृण्वतां नः सुश्लोकमौलिश्चरितामृतानि यैस्तत्त्वभेदे अधिलोहनादो लोहानलोहान सहलोकपालान् अशिक्लवत्यत्र हि सर्वतत्त्व निगाय वेदो अधिकृतप्रदितः येन प्रजानामुद आत्मकर्म रूपाभिधानं च विदां विदत् नारायणो विश्वसुडात्मयोनिः
एतश्च नो वर्णय विप्रवर्य परावरेषां भगवन् व्रतानि हि सुधानि मे व्यासमुखात्तभीक्ष्णम् अतृप्तमशुल्लसुगावहाणम देशां मृते कृष्ण कदा मृदौगात् अस्त्रप्रियातीर्थपदो अभिधानात् शत्रुषपसूरिविदित्यमाणात् यः कर्णनाडि पुरुषस्य यादो भवप्रदं गेहरतिं चिनत्ति मुनिर्विवक्षुर्भगवत् गुणानाम सहा विधे भारतमाह कृष्णः यस्मिन् नृणां ग्राम्य सुखानुपातिः मदिगृहीता नु हरे कदायां स सत्यदानस्य विवर्तमाना विरक्तिमन्यत्र करोति पुंसः हरे पदान स्मृति निर्वृतस्य समस्त दुःखात् ययमाशु तत्ते तान् सोच्य सोच्यान् हरे पदान स्मृति निर्वृतस्य समस्त दुःखात् ययमाशु तत्ते तान् सोच्य सोच्यान् अविदो अनुशोचे हरे कदायां विमुखानकेन शृणोति देवानिमिषस्तु येषाम् आयुर्गतापादगतिर्स्मृतीनाम् आयुर्वृदापादगतिर्स्मृतीनाम् अतस्य कौशारभ सर्वधातुः हरे कदाम्येव पदासुसारम् उद्धृत्य पुष्पेभ्य युवात्तपन्तो शिवाय न कीर्तयतीर्थकीर्तिः स विश्वजन्मस्थिति संयमार्थे कृतावतारः प्रगृहीत शक्तिः सकार कर्माणि अधिपुरुषाणि यानि स्मर कीर्तयतानि मह्यम् श्रीशुवाच स एवं भगवान् पृष्टः शत्र कौशारभिर्मुनिः वंसा निश्चय सात्तेन तमाह बहुमानयन् मैत्रेय उवाच साधु पृष्टं त्वया साधु लोकान् साधु अनुगृह्णता कीर्तिं विदन् वदा लोके आत्मना अधोक्षजात्मनः नैरचित्रं त्वयि शक्तः बादरायण वीर्यजे गृहीत अनन्यभावेन यत्त्वया हरिरीश्वरः माण्डव्यशावत् भगवान् प्रजा संयमनो यमः भ्रातृक्षत्र भुजिष्यायां जात सत्यवदी सुतात् भगवान् भगवतो नित्यं सम्मतसानुकश्चिच्च यस्य ज्ञानोपदेशाय मा आदिशत् भगवान् प्रजन् वदते भगवल्लीला योगमायोपप्रमिताः विश्वस्थित्युद्भवान्तर्ता उद्भवान्तार्ता वर्णयामि अनुपूर्वशः भगवान् एक आसेतम् अक्र आत्मात्मनं विभुः आत्मच्च अणुगदावात्मा नानामत्युपलक्षणः सवा एष तदा द्रष्टा नापश्यत् दृश्यमेकराट्टे मेने अनन्तमिवात्मानं सुप्तशक्तिर् असुप्तदृक् सा वा एतस्य संदृष्टः शक्ति सतात्मिका माया नाम महाबाहमेयेत निर्वमे विभुः कालवृत्त्यत् मायायां गुणमय्याम् अदोक्षजः पुरुषेण आत्मबोधेन वीर्यमादत्ते वीर्यवान् ततो अभवन् महत्तत्त्वम् अव्यक्तात् कालचोदितात् विज्ञानात्मा आत्मदेहस्थं यस्वं व्यञ्जं स्तमोनुतः यो अप्यांशगुण यो सो अप्यांशगुणगाळात्मा सो अप्यांशगुणकालात्मा भगवत् दृष्टिगोचरः आत्मानं व्यहुलतात्मा यस्वस्यास्य ससुक्षया महतत्वात् विगुर्बाणात् अहं तत्त्वं व्यजायते कार्यकरणकर्तृत्वबोधेन्द्रिय मनोमयः वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिधा अहं तत्त्वात् विगुर्बाणात् मनो वैकारिकत्वभूत् वैकारिकश्च ये देवः अर्थाभिव्यञ्जनं यतः तैजसान् इन्द्रियाण्येव ज्ञानकर्ममयानि च तामसो भूतसूक्ष्मादिर्यदकं लिङ्गमात्मनः कालमायां संयोगेन भगवद्वीक्षितं नभः नभसो अनुसृतं स्पर्शं विगुर्वण्य निर्ममे अनिलो अभि विगुर्वाणो नवसोरुबलान्वितः ससर्जरूप तन्मात्रं ज्योतिर्लोकस्य लोचनम् अनिलेन अन्विदं ज्योतिर्विगुर्वत् परवीक्षितं पादत्ताम्बूलसमयं कालमायां संयोगतः ज्योतिषाम्बो अणुसंसृष्टं विगुर्वत् ब्रह्मवीक्षितं मह्यं गुणमादत् कालमायां संयोगतः बोधानो नव आदिनं यद्भव्यावरावरं तेषां पराण संसर्गात् यदा संख्यं गुणान् विदुः एते देवा कला विष्णुः कालमायां सलिङ्गिनः नानत्वात् क्रियानीशाः प्रोच्य प्राञ्जलयो विभुं देववचुः नमामुदे देवपदारविन्दं प्रवन्नतापोप समादपत्रं यन्मूलखेद यदियोञ्जसोर संसार दुःखं बहिरुक्षिपन्ति दादर्य तस्मिन् भवे ईश जीवा तापस्त्रयेनोपहद न शर्मः आत्मन् लभन्ते भगवंस्तवाङ्घ्रि छायां सवित्यामद आशयेम वागन्ति यत्ते मुखपद्मनीरैश्चन्त सुवर्णैः ऋषयो विविक्ते यस्याहमश्वोद हरित्वरायः पदं तीर्थपदप्रपन्नः यच्छत्तया श्रुतवत्या च भक्त्या संरुज्यमाने
हृदये अवताये ज्ञानेन वैराग्य बलेन धीरः प्रजयम तत्ते अंग्रि सरोजबेडम विश्वस्य जन्मस्थिति संयमार्थे कृतावतारस्य पदां भुजन्ते प्रजयम सर्वे शरणं यदेश स्मृतं यच्छत् स्मृतं प्रयच्छत्यभयं स्वपुंसां यत्साणपन्थे असति देहगेहे ममाहमित्योड दुराग्रहाणां पुंसां सुदुरम वसुदो अभि पूर्याम भजयम तत्ते भगवन्ने पदाब्जम तान् वै यसत्वृत्तिभिर् अक्षिभिर्ये पराहृदान्तर्मनसः परेश अदो न पश्यन् तुर्गाय दोनम येदे पदन्त्यास येदे पदन्यास विलासलक्ष्म्याः वानेन देदेव कदा सुतयः प्रवृत्तभक्त्या रसदासया ये वैराग्यसारं प्रतिलप्य बोधम यदां च सान्व्युयुर् अहुण्डदिष्ट्यम् तदा परेच्छात्मसमाधियोग बलेन जित्वा प्रकृतिं बलिष्ठां त्वामेव धीरः पुरुषं विशन्ति तेषां श्रमः स्यान्न तु सेवयाते तत्ते वयं लोकः सुषुक्षयात्य त्वया न सृष्टस्त्रिभिर् आत्मभिः स्म सर्वे वियुक्तः स विहारतन्त्रमः स न शक्नुमस्तत् प्रतिहर्तवेदे यावत् बलं ते अजः हराम काले यदा वयं चान्नमदाम यत्र यदोपयेषां त इमे हि लोकाः बलिं हरन्त अन्नमदन्त्यनूहाः त्वं नः सुराणमसि सान्त्वयानां कूटस्थ अद्य पुरुषपुराणः त्वं देव सत्यं गुणकर्मयोनौ एतस्त्वजानय त्वं देव सत्यं गुणकर्मयोनौ रेतस्त्वजायं कपिमादते अजः अदो वयं सत्त्वप्रमुखा यतत्ते बभूविमात्मन् करवाम किं ते त्वं नः स्वचक्षु परिदेहि शक्त्या देवक्रियात्ते यत्नग्रहाणां श्री हरे नमः शरणं शरणं नमः गोविगार्जुनस्मरणं गोविन्द गोविन्द अष्टाध्यायः ऋषिर्वाच विदितासं स्वशक्तीनां सरिनाम् असमत्य सह प्रसक्तलोकतन्त्राणां विशाम्य गतिमीश्वरः कालसंख्यां तदा देवीं पिप्रचक्तिम् उरुक्रमः त्रयोविंशतितत्त्वानां गणं युगपदाभिसत् स्व अणुप्रविष्टबहमश्चेष्टारूपेण तं गणं भिन्नं संयोजयामास सुप्तं कर्म प्रबोधयन् प्रवृत्तकर्मा दैवनः त्रयोविंशतिको गणः प्रेरित अजनयत् स्वाभिर्मात्राभिर् अधिपुरुषं हरिणविशदा स्वस्मिन् मात्राया विश्वसुगणः शुक्षोभान्योन्यम् आसत्यः यस्मिन् लोकश्चराचरः हिरण्मयस्य पुरुषः सहस्रपरिवत्सरान् आण्डघोष उवासाप्सु सर्वसत्त्वबुर्मितः सवे विश्वसृजमो गर्भो देवकर्मात्मशक्तिमान् विपुपाच आत्मनात्मानम् एकता दशता त्रितः शेषसत्त्वानाम् आत्मां सह परमात्मनः हात्यो अवतारो यत्रासौ बोधक्रामो विपाव्यते सत्यात्मसादिदैव स आत्यात्मा स आदिदैवश्च स आदिबोध इति कृता विराट प्राणो दशविधा एकता हृदयेन च स्मरण विश्वसुजामीशो विज्ञापितमदोक्षजः विराजमदवत्स्वेन देजसैषं विवृत्तये अथ तस्यापि तप्तस्य गतिः चायतनानि निर्वित्यन्तदेवानां दानिद्मे वदतः शृणु तस्याग्निरास्यं निर्भिन्नं लोकपाल अभिषत्पदं वाचा स्वांसेन वक्तव्यं ययासु प्रतिपद्यते निर्भिन्नं ताडवरुणः लोकपाल अभिषत् हरेः जिह्वयांसेन च रसं व्यायासु प्रतिपद्यते निर्भिन्ने अस्मिनो नासे विष्णुराभिषतां पदं प्राणेनांशेन गन्धस्य प्रतिपत्तिर्यदो भवेत् निर्भिन्ने अक्षिणी त्वष्टा लोकपाल अभिषत् विभोः चक्षुषांसेन रूपाणां प्रतिपत्तिर्यदो भवेत् निर्भिन्नान् यस्य चर्मणिः लोकपाल अनिलो अभिषत् प्राणेनांशेन संस्पर्शं येन प्रतिपद्यते कर्णापस्य विनिर्भिन्नौ दिष्टिं स्वं विविशुद्दिशः श्रोत्रेणांशेन सप्तस्य सिद्धिं येन प्रपद्यते त्वचमस्य विनिर्भिन्नां विविशुद्दिष्टिम् औषधीः अंशेन रोमभिः कण्डुं यैरसौ प्रतिपद्यते मेत्रं तस्य विनिर्भिन्नं सदिष्टिं क उपाविशत् रेतसंशेन येन असौ आनन्तं प्रतिपद्यते उदं पुंस विनिर्भिन्नं मित्रो लोकेश आविशत् पायनंशेन येन असौ विसर्गं प्रतिपद्यते हस्तावस्य विनिर्भिन्नौ इन्द्रौ स्वर्पतिराविशत् वार्तयांशेन पुरुषः यदा वृत्तिं प्रपद्यते पादावस्य विनिर्भिन्नौ लोकेश विष्णुराविशत् गत्यास्वांशेन पुरुषो यया प्राप्त्यं प्रपद्यते वृत्तिं चास्य विनिर्भिन्नं भागीशो दिष्टिमाविशत् बोधनांशेन बोद्धव्य प्रतिपत्तिर्यदो भवेत् हृदयं चास्य विनिर्भिन्नं चन्द्रमा दिष्टिमाविशत्
मनसांसेन येन असो विक्रियां प्रतिपद्यते आत्मानं चास्य निर्भिन्नम् अभिमानो अभिषत्पदम् कर्मणांशेन येन असो कर्तव्यं प्रतिपद्यते सत्त्वं चास्य विनिर्भिन्नं महान् दृष्ट्यम् उपाविशत् चित्तेनंशेन येन असो विज्ञानं प्रतिपद्यते शेष्णो अस्य द्यौर्धरा तत्त्वं कं नाभिरुदपत्यते गुणाणमृतयोगेषु प्रदीयन्ते सुरातयः आत्यन्तिकेन सत्त्वेन दिवं देव प्रभेदिरे तरं रजस्वभावेन प्रणयोगे च ताननु तार्तिकेन स्वभावेन भगवन्नाभिमाश्रिताः उभयोरन्तरं व्योमये तत्पार्षतां गणाः भगवतो अवर्तत ब्रह्मपुरुषस्य गुरुत्वः यस्तुन्मुखत्वात् वर्णानां मुख्य अभूत् ब्राह्मणो गुरुः बाहुप्यवर्तत शत्रुर्शत्रुयस्तदनुव्रतः यो जातस्त्रायदे वर्णन पौरुषः कण्टकक्षतात् यशो वर्तन्त तस्योर्लोक वृत्तिकरीर्विभोः वैश्यस्तदुद्भवो वार्तां नृणां यः समवर्तयत् पत्यं भगवतचक्रे शुश्रूषा धर्मसिद्धये तस्यां जात पुरा सूत्रो यत्प्रत्या दृश्यते हरिः येदे वर्णस्वधर्मेण यजन्ति स्वगुरुं हरिं सत्तया आत्मविशुद्ध्यर्थं यज्जात सखवृत्तिभिः एतशत्रुर्भगवतो दैवकर्मात्मरूपिणः कः शतत्यात् उपाकर्तम योगमाया बलोदयम् अदा विकृतयाम्यङ्ग यथामति यथाश्रुतम् कीर्तिं हरे स्वां सत्कृतं गिरमन्या अभिदासदिम् एकान्तलाभं वचसोन पुंसां सुश्लोकमौळे गुणवादमाहुः सुदस्य विद्वद्भिरुपाकृतायां कदा सुतायम् उपसंप्रयोगम् एकान्तलाभं वचसोन पुंसां सुश्लोकमौळे गुणवादमाहुः सुदस्य विद्वद्भिरुपाकृतायां कदा सुतायम् उपसंप्रयोगम् आत्मनावसितो वत्स महिमा कविना आदिना संवत्सर सकर्षन्ते दिया योह विपक्वया अदो भगवदो माया मायनामपि मोहिनी यत् स्वयं चात्मपत्मात्मा न वेद किमुदा परे यदो अप्राप्य न्यवर्तन्त वाचश्च मनसा सह अहं चान्यमे देवस्तस्मै भगवते नमः श्री हरे नमः शरण नमः गोविगाचरणस्मरण गोविन्द गोविन्द अथ सप्तमोऽध्यायः श्रीशुकोवाच एवं ब्रुवाणमैतयम तैवायन सुतो बुधः प्रणयन्निव भारत्य विद्रः प्रत्यभाषत यद्रुवाच ब्रह्मन् कथं भगवतः चिन्मात्रस्य आविकारिणः चिन्मात्रस्य आविकारिणः क्रीडया चाभियुज्येरन् निर्गुणस्य गुणाक्रियाः क्रीडायामुद्यम अल्पस्य कामश्चिक्रीडिशान्यतः सदस्तृप्तस्य च कथं निवृत्तस्य सदान्यतः आश्राशिक्त भगवान् विश्वम् गुणमय्य आत्ममायया दयः संस्थापयत्येतत् भूयः प्रत्यभिदास्यति देशदकालदयो असौ अवस्थादस्पदो अन्यतः अविलुप्त अवबोधात्मा स युज्येदाचय कथम भगवान् एक एवेश सर्वक्षेत्रेषु अवस्थितः आमुष्य दुर्भगत्वं वा क्लेशो वा कर्मभिः कुतः एतस्मिन् मे मनोवृत्तन् इत्यदि अज्ञानसङ्कटे तन्न पराणुद विभो कस्मलं मानसं महत् श्रीशुकोवाच स इत्थं चोदितः शत्र तत्त्वजिज्ञासना मुनिः प्रत्यह भगवच्चित्तः स्मयन्निव वदस्मयः मैत्रेयवाच सेयं भगवतो माया येन निरुत्यते ईश्वरस्य विमुक्तस्य कार्पण्यमुद वन्तनं यदत्तेन विदामुष्य पुंस आत्मविपर्ययः प्रदीयत उपद्रष्टुः स्वशिरश्चेदनादिकः यदा जले चन्द्रमस कम्बादिस्तत्कृतो गुणः दृश्यते असन्नपि द्रष्टुर् आत्मनो अनात्मनो गुणः सवै निवृत्ति निर्मलः वासुदेवानुकम्पया भगवद्भक्तियोगेन तिरोदत्ते शनैरिह यदन्त्रियो वराम अद द्रष्टात्मनि पदे हरो विलीयन्ते तथा क्लेशः संसुप्तस्येव कृष्णसः अशेष संक्लेश समं विदत्ते गुणानुवाद श्रवणं मुरारेः कुलपुनस्तच्चरणारविन्द पराग सेवारधिरात्मलप्ता अशेष संक्लेश समं विदत्ते गुणानुवाद श्रवणं मुरारेः कुलपुनस्तच्चरणारविन्द पराग सेवारधिरात्मलप्ता पितृवाच संजन संशयो मह्यं तव सुप्तासीना विभो उभयत्रापि भगवन् मनो मे संप्रसावति सात्वे दत्तव्या हृदं विद्वन्न आत्ममायायनं हरेः आवात्यवर्तं निर्मलं विश्वमूलं च यद्बहिः यश्च विमूढतमो लोके यश्च बुद्धिः परं कदः तापुपो सुखमे देते क्लेश्यत्य अन्तरितो जनः अर्थाभावं विनश्यत्य प्रदीतस्यापि आत्मनः तं चापि युष्मच्चरणं
सेवयाहं परानुदे यत्सेवया भगवतः कोडस्तस्य महत्वशः रतिरासुभ भवत्यभ्यः पादयोर्व्यसनात्मनः दुराभाष्यल्पतपसः सेवा वैकुण्ठवत्मसु यत्रोपगीयते नित्यं देवदेव जनार्दनः। यस्य मूढतमो लोके यस्य बुद्धिः परं गतः यस्य मूढतमो लोके यस्य बुद्धिः परं गतः तावुपो सुखमेधेरे क्लिश्यत्य अन्तर्हितो जनः अर्थाभावं विनश्यत्य प्रदितस्यापि आत्मनः तं चापि युष्मच्चरणसेवयाहं परानुदे यत्सेवया भगवतः कूटस्थस्य मोदत्विषः अधिरासो भवेत्तीव्रः पादयोर्व्यसनात्मनः दुरावह्यल्पतपसः सेवा वैकुण्ठवत्मसु यत्रोपगीयते नित्यं देवदेव जनार्दनः सुष्टाग्रे महदादीनि स विहाराण्य अनुक्रमात् देव्य विराजम् उत्सृत्य तमनु प्राविशत्विभुः यमहोरात्यं पुरुषं सहस्राङ्घ्रि ऊर्बाहुकं यत्र विश्वम् इमे लोहः सविगासं समासदे यस्मिन् दशविधः प्राणः सेन्द्रियार्थान्द्रिय स्त्रीवृत् प्रियरिदो यदो वर्णस्तद्विभूतिर्वतस्पनः यत्र पुत्रश्च पौत्रश्च न त्रिभिः सह गोत्रजैः प्रजाविचित्राकृतयः कृतय आसन् व्यापिरिदं ततं प्रजापतिनं सपदिश्चक्लुपे पदिश्चक्लुपे कान् प्रजापतिन् सर्गाश्चैव अनुसर्गांश्च म्हणून मन्वन्तरादिवान् एतेषामपि वंशांश्च वंशानुचरितानि च प्रपर्यतस्थिके लोका भूमिर्मित्रात्मजा वसते तेषां संस्थां प्रमाणं च भूर्लोकस्य च वर्णय्य दिव्यमानुषदेहानां शरीरशुभपदत्रीणां वदनसर्गसंव्यूहं गार्भस्पेदतिजोद्भितां गुणावतारेरस्य सर्गस्थित्यप्ययाश्रियं सजितश्रीनिवासस्य व्याचक्ष्वोदारविक्रमं वर्णाश्रमविभागंश्च रूपशीलस्वभावतः ऋषीणां जन्मकर्मादि वेदस्य च विघर्षणं यज्ञस्य च विधानानि योगस्य च पदप्रभो नैष्कर्म्यस्य च साङ्ख्यस्य तन्त्रं वा बहुस्मृतं पाखण्डपदवैषम्यं प्रतिलोम निवेशनं जीवस्य गतयो वाश्चः यावतिर्गुणकर्मचाः धर्मार्थकाममोक्षाणां निमित्तान् अविरोधतः वार्ताय दण्डनीयश्च श्रुतस्य च विधिं कृतक शास्त्रस्य च विधिं ब्रह्मणे पितॄणां सर्गमेव च मधः नक्षत्रतारणं काल अवयव संस्थितिं दानस्य तपसोभाभिः यच्चेष्टापूर्तयो फलं प्रवसस्तस्य यो दर्वः यश्च पुंस उदापदि येन वः भगवस्तुष्येत् धर्मयोनिर्जनार्दनः सम्प्रसीदति वा येषाम् एतत् आख्याहि चाणक अणुव्रतानां शिष्याणां पुत्राणां च त्वजोत्तम अनावृष्टमपि ब्रूयुः गुरवो दीनवत्सलः तत्पाणं भगवस्तेषां कथिता प्रतिसङ्क्रमः तत्रैवं क उवासिरन् क वो स्वित् अनुसेरते स्वित् अनुशेरते प्रसास्य संस्थानं स्वरूपं वा परस्य च ज्ञानं च नैगमं यत्तत् गुरुशिष्यप्रयोजनं निमित्तानि च दस्यः प्रोक्तान् ज्ञानः सूर्यभिः निमित्तानि च दस्यः प्रोक्तान् ज्ञानगतोर्भिः स्वदो ज्ञानं कुत पुंसां भक्तिवैराग्यमेव वा एधर्म प्रच्छेद प्रश्न हरे कदम कर्म विवित्सया ब्रूहि व्याख्यास्य वित्रत्वात् अजया नष्टचक्षुषः सर्वे वेदस्य यज्ञस्य तपो दानानि चानक जीव अवयप्रदानस्य न कुर्वीरन् कलामपि श्रीशुगोवाच स इत्थमापृष्टपुराणकल्पः गुरुप्रदानेन मुनिप्रदानः प्रवृत्तः श्व भगवत्कथायां संयोजितस्तं प्रहसन्निवाह श्रीहरे नमः शरणं गोपिकार्जुनस्मरणं गोविन्द गोविन्द। अदाष्टमोऽध्यायः। मैत्रेयवाच सत्सेवनीयो बदवूरुवंशो यल्लोकपाल भगवत्प्रधानः बहुविदेहाजित कीर्तिमानं पदे पदे नूतनयस्य अभीक्ष्णं सोऽहं नृणां शुल्लसुखाय दुःखं महत्कथानां विरमाय तस्य प्रवर्तये बाहवदं पुराणं यदाह साक्षात् भगवान् ऋषिभ्यः आसीनं उर्व्यां भगवन्तमात्यं सङ्घर्षणं देवम् अकुण्ठसत्त्वं विभत्सवस्तत्त्वमत परस्य कुमारमुख्य मुनियो अन्वपृच्छन् स्वमेव दृष्ट्यं बहुमानयन्तं यं
वासुदेव अविद्तममनन्ति प्रत्यतदाक्षाम्बुज कोशमीषत् उन्मीलयन्तम विबुधोदयाय स्वतुन्युदात्रैः स्वजडाकलापैः उपस्पृशन्तश्चरणोपदानं पद्मं यदच्चन्ति अहिराजकन्या सप्रेम नाना बलिभिर्वराताः मुहुर्गणन्तो वचसानुरागः स्खलत् पदेन्नास्य प्रधानसज्ञाः किरीटसहस्रमणिप्रवेगं प्रत्युदितोत्ताम अनासहस्रं रक्तं कलयितत् भगवत्तमेन निवृत्तिधर्माभिरताय देन सनत्कुमार यत्सश्चाह पृष्टः सांख्यायनायांग तदव्रताय सांख्यायन पारमहंस मुख्यो विवक्षमाणो भगवान विभूति विवक्षमाणो भगवत विभूतिः जकाद सो अस्मद् गुरवे अन्विदाय पराशरायाद बृहस्पतिश्च ब्रवाच मह्यं स दयालु रक्तो मुनिप्रोलस्त्यन पुराणमत्यं सोऽहं दवैदत् कथमासि कथयामि वत्सः सत्तालभे नित्यमनुव्रताय उदाप्रदं विश्वमिदं तथा सित् यन्नित्र्यां मीलितृङ् यमिलयत् अहिन्द्रतल्पे अधिशायन एकः तत्क्षणः स्वात्मतदौ निरीहः यो अन्धशरीर अर्पित बोधसूक्ष्मः कालात्मिकां शक्तिमुदीरयाणः उवास तस्मिन् सरले पदे स्वे यदा नडोदारणि नृत्यवीर्यः चतुर्युगानं च सहस्रमप्सु स्वपन् स्वयोदितया स्वशक्त्या कालाख्यया आसादित कर्मतन्त्रः लोकान् अभितान् सदृशे स्वदेहे दस्यार्थ सूक्ष्माभि निविष्टदृष्टेः अन्तर्गतो अर्थो रजसा धनीयान् गुणेन कालान् गतेन वित्तः सूक्ष्यं तथा विद्यत नाभिदेशात् स वत्मघोष सकसोदतिष्ठत् कालेन कर्म प्रतिबोधनेन स्वरोचिषा तत् सरलम विशालम विद्योदयन् अर्क इवात्मयोनिः तल्लोक पद्मं स भू एव विष्णुः प्रविविशत् सर्वगुणापवासं तस्मिन् स्वयं देवमयो विदाता स्वयं भुवं यं स्म वदन्ति सो अभूत् तस्यां स चाम्बोरुह कर्णिकायाम् अवस्थितो लोकम् अपश्यमानः परिक्रमन् व्योम्नि निवृत्तनेत्र चत्वारि लेभे अनुदिशं मुखानि दस्माद्युहान्त श्वसना बगूर्न जलर्मि चक्रात् सरलात् विरूढम् उपासित कञ्चमु लोकतत्त्वम् आत्मानम् अत्ता विदता अधिदेवः कयेशसो असौ अहम् अब्जपृष्ठ एतत् कुतो वा अब्जमनन्य दप्सु अस्ति ह्यदस्तादिह किञ्चन एतत् अधिष्ठितं यत्र सदा नो भाव्यं स इत्थमुत्प्रेक्ष्य तदब्जनालं नाडिभिः अन्तर्जलम् आविवेश नार्वगतस्तत् स्करणालनालं नाभिं विचिन्वंश तत् अचिन् अविन्तदाचः तमस्य भारे वितरात्मसर्गं विचिन्वतो अवुत् समूहां स्त्रीनेभिः यो देहपाचं भयमीरयाणः परीक्षुणोत्यायुरजस्य खेदिः तदोह निवृत्ता प्रतिरप्तकामः स्वदिष्टिमासात्य पुनत्स देवः सनज्जितस्वासनिवृत्तिचित्तो यशितत् आरूढं समाधियोगः तदो निवृत्तो अप्रतिरप्तकामः स्वदिष्टिमासात्य पुनस्स देवः सनज्जितस्वासनिवृत्तिचित्तो यशितत् आरूढ समाधियोगः कारणेन सो अज पुरुषायुषाभिः प्रवृत्तयोगेन विरुडबोधः स्वयं ततन्तहृदये अपस्यत यन्न पूर्वं मृणालगौरा यदशेष भोग पर्यङ्ग एकं पुरुषं सयानं अनाथपत्रायुधमुत्तरत्न च्युभिर्हतत्वान्तयुगान्ततो ये प्रेक्षां शिबन्तं हरिदोबलात्रेः संध्याप्रणीवेरुरु रुक्ममुत्नः रत्नोददारौषधी सौमनस्य वनस्रजो वेणुभुजाङ्घ्रिभाङ्घ्रेः आयामदो विस्तरतः स्पमाणं देहेन लोकत्रय संग्रहेण विचित्र दिव्य आभरण अंशगाणां कृतश्रयाभासित वेषदेहं पुंसां स्वकामाय विविक्त मार्गे आत्यच्छदाम काम दुःखाङ्घ्रि पद्मं प्रदर्शयन्तं कृपया नहेन्तु मयोग भिन्न अंगुली चारपत्रम मुखेन दोहार्ति हरस्मितेन परिस्फुरत् कुण्डलं मण्डितेन सोनायुधेन अदरबिम्बवासा प्रत्यर्हयन्तं सोनसेन सुपुर्वा
कदंब किंचल्क प्रसंग वासस स्वलंकृतं मे गलया इदं बे हारेन चाणंत दनेन वत्स श्रीवत्स वक्षस्थल वल्लभेन पर्वत्य केयूरमणि प्रवेग पर्यस्त दोर्दंड सकर्ष सागम अव्यक्त मूलम भुवनांग्रिपेन्द्रम अहिंद्र भोगेर अधिवीत वल्सम पर्वत्य केयूरमणि प्रवेग पर्यस्त दोर्दंड सकर्ष सागम अव्यक्त मूलम भुवनांग्रिपेन्द्रम अहिंद्र भोगेर अधिवीत वल्सम चराचरौघो भगवन् महित्रम अहिंद्र बंतुम सरलोभकूडम किरीट सहस्र हिरण्य शुंगम आविर्भवत् कौस्तुभ रत्नगर्भम किरीट सहस्र हिरण्य शुंगम आविर्भवत् कौस्तुभ रत्नगर्भम निवेदम अम्नायम मधुव्रत श्रिया स्वकीर्तिमय्या वनमालया हरिम सूर्यंत वायुवाग्नि आगमम त्रितामभिः परिक्रमत् प्रातनिहिर दुरासदम दर्श्यवत्तन्नाभि सरस सरोजम आत्मनमंब स्वसनम बियच्च तदर्श देवो जगदो विदातः नाद परम लोक विसर्ग दृष्टिः स कर्मपे च रजसोभ रक्तः प्रजा सुषुक्षन् नियदेव दृष्ट्वा प्रजा सुषुक्षन् नियदेव दृष्ट्वा अस्तत्विसर्ग अभिमुखस्तमित्यम् अव्यक्तवत्मन्य अभिवेशितात्मा श्री हरि नमः श्री हरि नमः श्री हरि नमः गोविगार्जुनस्मरण गोविंद गोविंद अदनवमोऽध्यायः ब्रह्मस्तुति पढ़िला अदनवमोऽध्यायः ब्रह्मवाच न्यादासि मे अत्य सुचिरानदेहपाचं न ज्ञायते भगवतो गतिरित्यवत्यं नान्यत्वदस्ति भगवन्न विजन्न सुत्तम नान्यत्वदस्ति भगवन्नपि तन्न सुत्तम माया गुण व्यधिकरात् यत्वरुर्विपासि रूपं यदेतत् अवबोध रसोदयेन सस्मन्निवृत्त समसः सतनुग्रहाय आदव गृहीतम् अवतार सदैक बीजं यन्नापि पद्मभवनात् अहम् आविरासम् नाद परं परम यद्भवतः स्वरूपम् आनन्तमात्रम् अविकल्पम् अवित्तवच्चः पश्यामि सुजम् एकम् अविस्ममात्मन् भूतेन्द्रियात्मकम् अतस्त उपासितोऽस्मि तत्त्वा इदं भुवनमङ्गलमङ्गलाय ध्यानेस्मनो दर्शितं त उपासकानां तस्मै नमो भगवते अन्वितेम दुत्यं यो अनातृतो नरकवाग्भिरसत्प्रसङ्गैः चरणाम्बुजकोशगन्तं जक्रन्ति कर्णविबरहेश्वरिवादनीतं भक्त्या गृहीतचरणः परयाच्च देशं नापैषि नाथ हृदयां पुरुषात् स्वपुंसां तावद्वयं द्रविणकेह सुहृन्निमित्तं शोकस्पृहा परिभवो विपुलश्च लोभः तावन्ममेति असत् अवग्रह आर्तिमूलं यावन्नदे अङ्घ्रिमभयं प्रवृणीतलोकः दैवेन ते हदतियो भवदस्प्रसङ्गात् सर्वाशुभोपशमनात् विमुखेन्द्रियाये कुर्वन्ति कामसुकलेशलभाय दीना लोभाविबोधमनसो अकुशलानि शाश्वत् श्रुतति धातुपरिमा मुहूर्त्यमाणः शीतोष्णपादवर्षैरितरेतराश्च कामार्पिण अच्युत रुषाच सुदुर्भरेण संवत्सते मनोवरुक्रमसीतते मे यावत्पृथक्त्वम् इदमात्मन इन्द्रियार्थमाया बलं भगवतो जन ईश पश्येत् तावन्न संसदि रसो प्रतिसंक्रमेण व्यक्ताभि दुःखनिबहम वहति क्रियार्था अक्ष्म्यापदार्थकरणा निषेधनिश्चयाणा नाना मनोरथधिया क्षणभग्निनिद्राः दैव हदात्तरचना दृशयो अविदेव यस्मत्प्रसङ्गविमुखा इह संसरन्ति त्वम्भावयोगपरिभावित हृत्सरोच आत्सेः सुदेक्षितपदो ननु नाथ पुंसां यद्यद्यान्तबुरुकाय विपापयन्ति तत्तत्तपो प्रणयसे सदनुग्रहाय नादिप्रसीदति तदोपचितोपचारैराराधित सर्वगणेशति पत्तकामहि यत्सर्वबोधतय्या असत् अलप्ययैको नानाजनेष्व अभिहितः सुहृदन्तरात्मा पुंसामदो विविधकर्मभिरात्मरात्यैः धारणचौक्रतपसा व्रतचर्या च आराधनं भगवदस्तव सत्क्रियार्थो धर्मार्पितकर्किचित् त्रियदेन यत्र सत्त्वस्वरूपम् अहसैव निवेद वेद मोहाय बोधदृशनाय नमः परस्मै यस्वद्भवस्थितिलयेषु निमित्तलीला रासाय दे नमः इदं चक्रमेश्वराय अस्यावतार गुणकर्म विडम्बनानि नामानि ये
यस्यापदार गुणकर्म विडम्बनानि नामानि विजये असुभिगमे व्यवसा गृह्णन्ति दे नैह जन्म समलम सहसैव हित्वा संयान्त्य अभाव्रतं मृदं तमजं प्रपद्ये यो वा अहं च गिरिशश्च इव स्वयं च स्थित्युद्भव प्रलयहेतव आत्ममूलम वित्वा त्रिपात् वव्रत एक गुरु प्ररोहस्तस्मै नमः भगवते भुवनत्रमाय लोक विकर्म निरतः कुशल प्रमत्त कर्मन् ययम तत्वुदिते भवदच्छनेस्मे यस्तावदस्य बलवानिह जीविताशाम सत्यचिनत्य अनिमिषाय नमोस्तु तस्मै यस्मात् बिभेमि अहमपि ते वरात् दृष्टिम् अत्यासित सकललोक नमस्कृतं यत्तत् अत्यासितः सकललोक नमस्कृतं यत् ते वे तपो बहुसभो अवरुत्समानस्तस्मै नमो भगवते अधिमहाय तुभ्यम् दिव्य मनुष्य विबुधादिश जीवयोनिषु आत्मेच्छया आत्मकृतच्छेद परिप्सया यः रेम निरस्त रदिर् आप्यवरुत्त देहस्तस्मै नमो भगवते पुरुषोत्तमाय यो अविद्यया अनुपहतो अभितसत्ववृत्त्या नित्रामुवाह जडरिकृतलोकयात्रः अन्धजले अहिकशुपुः स्पर्शानुकूलां विमोर्विमालिनी जनस्य सुखं विवृण्मन्ने यन्नाविभत्त भवनात् अहम् आसुमिद्य लोहत्रयोपकरणो यदनुग्रहेण तस्मै नमस्तवुतरस्तभवाय द्योः यत्रावसान विकसन् नलिने क्षणाय सोऽयं समस्त जगतां सुकृतेक आत्मा सत्त्वेन जन्मृड्यते भगवान् भगेन देन वेमे दृशम् अनुस्पृशदात्यदाहं शक्ष्यामि पूर्वपतितं प्रणतप्रियो असु येष प्रपन्नवरदो रमयः आत्मशक्त्या यद्यत् करिष्यति गृहीतगुणावतारः तस्मिन् स्वविक्रमविदं सृजतो अभिचेदो युञ्चेद कर्म समलं च यदा विजह्यां नाभिहृदादिह सदो अम्बसि यस्य पुंसो विज्ञानशक्तिरहमासुम् अनन्तशक्तिः रूपं विचित्रमिदमस्क्य पिबुर्वदो मे मारीऋषिश्च निगमस्क्य गिरं सविसर्गः सो असु अदप्रकरणो भगवान् विवृत्त प्रेमास्पदेन नयनां बुरुखम विजृम्भन्ने उत्थाय विश्वविजयाय च नो विषादम मात्या गिराव नयदात् पुरुषपुराणः मैत्रिवाचन स्वसंभवने साम्यैवम तपो विद्या समाधिभिः यावन्मनोवच स्वत्वररामत्स किन्नवत् अदाभिप्रेतमन्वीक्ष्य ब्रह्मणो मधुसूदनः विषण्ण चेतसंज्ञेन कल्पव्यधिकराम्बसा लोकसंस्थानविज्ञान आत्मन परिगित्यतः तमाह गादया वाचा कास्फलं समयन्निव श्रीभगवानुवाच मा वेदकल्पगास्तन्द्रिं सर्ग उत्तममावह तन्मया आवादितं शक्रे जन्मं प्रार्थयते भवान् भूयस्तन्दव आदिष्ट विद्यं चैव मदाश्रयं ताप्यं अन्धहृदि ब्रह्मन् लोहान् द्रक्ष्यस्य अपावृतमन् तदात्मनि लोके च भक्तियुक्तं समाहितः द्रष्टासि मां तदं ब्रह्मण्मयि लोकं स्तुमात्मनः यदा तु सर्वभूतेषु दारुषु अक्तिमिव स्थितं प्रतिचक्षेतमां लोको जह्यात् तस्यैव कास्फलं यदा रहितमात्मानं भूतेन्द्रियगुणाशयैः स्वरूपेण मयोभेदं पश्यन् स्वराज्यं ऋच्छति नानाकर्मविधानेन प्रजा बह्वी सुक्षतः न आत्मा वसितत्यस्मिंस्ते वर्षयानं मदनग्रहः ऋषिमात्यं न आत्मौ असितत् यस्मिंस्ते वर्षयान मदनग्रहः ऋषिमात्यं न बध्नाति पापयांस्त्वं रजोगुणः जन्मनो मयि निर्बद्धं प्रजा संसुजितो अभिदे ज्ञातो अहं भगवदात्सत्य दुर्विज्ञेयो अभिदेहि नाम जन्मं त्वं मन्यसायुक्तं बोधेन्द्रिय गुणात्मभिः दुभ्यं मद्विजिकित्सायाम् आत्मा मे दर्शितो अबहिः नालेन सरले मूलमपुष्करस्य विचिन्वतः यच्च कर्ताङ्गमस्तोत्रं मत्कथाप्युदयाङ्गितं यत्त्वादवसिते निष्ठा स एष मदनुग्रहः प्रीतो अहमस्तु वर्तन्ते लोकानां व्यतियच्छया यदस्तौषी गुणमयं निर्गुणं मानुवर्णयन्
ये येदेन पुमान् नित्यं स्तुत्वा स्तोत्रेण मां भजेत् तस्यासु सम्प्रसीदयं सर्वकामपरेश्वरः भूतेन तपसा यज्ञदानयोगं समाधिना रातं निश्चयसंसां तत्त्वविन्मदम् अहमात्मात्मनां दातः प्रेष्ठसन् प्रयसमपि अधोमयीरतिं कुर्यात् देहादिर्यत्कृते यत्कृते प्रियः सर्ववेदमयेनेदम् आत्मना सर्ववेदमयेनेदम् आत्मना आत्मयोनिना प्रजासुच यथा पूर्वं याश्च मय्यनुशेरते मैत्रेवाच तस्मा एवं जगत्सृष्टे प्रधानपुरुषस्वरः व्यज्येदं स्वेन रूपेण कञ्चनापस्थिरोदते। श्री हरे नमः। शरण शरण गोपिकार्जुन गोविंद गोविंद। अथ दशमोऽध्यायः। विदुर्वाच अन्तर्हिते भगवति ब्रह्मलोह पितामह प्रजा ससज्जकथितः दैहिकीर् मानसीर्विभुः ये च मे भगवन् पृष्ठस्त्वय्यत्ता बहुवित्तम दान वदस्वानुपूर्व्येन चिन्तिन सर्वसंशयान्। सुदुवाच एवं संचोदितस्तेन क्षत्र कौशारव मुनिः प्रीतः प्रत्याहतान् प्रश्नान् हृदिस्थानते भार्गव। मैत्रेवाच विरिञ्च अपि तथा चक्रे दिव्यं वर्षशतं तपः आत्मन्यात्मनमावेश्य यतः भगवनतः तद्विलोक्य अब्जसम्भूतो वायुना यदधिष्ठितः पद्ममम्बस्य तत्काल कृतवीर्येण कम्पितं तपसा स्येदमानेन विद्यया चात्मसंस्थया वृत्तविज्ञानबलो न्यपात् वायुम सहाम्बसा तत्विलोक्य वियत्व्याभिः पुष्करं यदधिष्ठितम् अनिललोहान् प्राक्लीनान् कल्पितास्मित्यचिन्तयत् पद्मकोशं तथा विषयः भगवत्कर्मचोदितः एवं जपांक्षी उरुता त्रिधा भाव्यं त्रिसप्तता एतावञ्चेपलोकस्य संस्थापेद समाहृतः धर्मस्य निमित्तस्य विभागः परमेष्ट्यसु। विदुर्वाच यथार्थ बहुरूपस्य हरिरद्भुतकर्मणः कालाख्यं लक्षणं ब्रह्मणि यथा वर्णयन् प्रभो। मैत्रेवाच गुणव्यतिकराकारो निर्विशेषो अप्रतिष्ठितः पुरुषस्तत्त्वोपादानम् आत्मानं लीलया सृजत् यस्मै ब्रह्मतन्मात्रं संस्थितं विष्णुमायः यस्मरेण परिच्छिन्नं कालेन अव्यक्तमूर्तिना यदेदानीं तथा कृत्य पश्यत् अप्येदत् ईदृशम् सर्गो नवविधस्तस्य प्राकृत वैकृतस्तु यः कालद्रव्यगुणैरस्य त्रिविधप्रतिसङ्क्रमः आद्यस्तु महतः सर्गो गुणवैषम्यम् आत्मनः यदीयस्तहमो यत्र द्रव्यज्ञानक्रियोतयः बोधसर्गस्तृतीयस्तु तन्मात्रो द्रव्यशक्तिमान् चतुर्थ ऐन्द्रिय सर्गो यस्तु ज्ञानक्रियात्मकः वैकारिको देवसर्ग पंचमो यन्मयं मनः षष्ठस्तु तमसः सर्गो यस्तु अबुद्धिकृत प्रभो षडिमे प्राकृता सर्गः वैकृतानविर्मे शृणु रजो वाजो भगवदो लीलयं हरिमेरसः सप्तमः मुख्य सर्गस्तु षड्विधस्तस्तुषां च यः वनस्पत्यौषधि रथत्वक् सारा विरुद्धो त्रमाः उष्वदसस्तम प्राय अंधस्पर्श विशेषिणः उष्वदसस्तम प्राय अंधस्पर्श विशेषिणः तिरश्चाम अष्टम सर्ग स्व अष्टाविंशतिदो मतः अविदो बोरितमसो अविदबोरितमसो घ्राणज्ञः श्रुत्यवेदिनः औरज महिष कृष्ण सुगरः कपयोरुः ते सभा पसवश्चेमे अविरुष्टश्च सप्तम करो अस्वतरो कौर सर्वश्चमरी तथा येदे चैक सभा सप्तः शृणुः पंचनखान् पशुन् स्वासुकालो मृगो व्याकुलः वाद्यालः ससल्लघौ सिंह कपिर्गज कुर्मः गोदा च महरादयः काङ्गकृत वडस्त्येन वासपल्लूक बर्हिणः हंससारस चक्राक्ष्व काको उलुक आदये कगाः अर्वकशोदस्तु नवमः शतरेकविदो नृणाम् अजो अधिका कर्मपराः दुःखेर्च सुगमानिनः वैकृतास्त्वय ये वैदेहे देवमहर्गश्च सप्तम वैकारिकस्तु यप्रोक्तः कौमारस्तु वैयात्मकः देवसर्गश्च अष्टविधो विबुधा पितरो असुराः गन्धर्वाप्सरसः सिद्धा यक्षरक्षांश्चारणः भूतप्रेतपिशाचाश्च विद्याधरः किन्नरातयः दशैते विद्राख्यादा सर्गस्ते विश्वसुकृताः अध परम प्रवक्ष्यामि वंशान् मन्वन्तराणि च एवं रजप्रदक्षिष्टा कल्पादिषु आत्मभूर्हरिः सृजत्यमोघ संकल्प
आत्मैव आत्मैव आत्मना आत्म आत्मैव आत्मनम आत्मना श्री हरे नमः श्री हरे नमः श्री हरे नमः ओविगा जीवनस्मरण गोविंद गोविंद अदे एकादशोऽध्यायः मैत्रीवाच अदे एकादशोऽध्यायः मैत्रीवाच सर्व सत्यशेषाणाम् अनेको असंविदः सदा परमाणुसव इत्ययो ऋणम् ऐक्य ब्रह्मो यतः सदैव परात् बलात्तस्य स्वरूपापस्थितस्य यत् ऐवल्यं परममहान् अविशेषो निरन्तरः एवं कालो अप्यनुमितः सौक्ष्म्ये स्थौल्ये च सप्तमः संस्थानं भुक्त्वा भगवान् अव्यक्तो व्यक्तभुक्विभुः सकाल परमाणुर्वै यो भुङ्क्ते परमाणुदां सदा अविशेषभुक्त्यस्तुः सकालः परममहान् अणुत्वौ परमाणुः स्यात् त्रसरेणस्त्रयः स्मृतः जलार्करश्म्यापगतः हमेव अणुपदन्नहात् त्रसरेण त्रिकम भुङ्क्ते यकालः स त्रिडि स्मृतः साधभागस्तु वेदः स्यात् तैस्त्रिभिस्तु तपस्मृतः निमेषस्त्रीवल्लभो ज्ञाय आम्नादस्ते तयक्षणः क्षणान् पञ्चविदुः काष्ठं लघु दशपञ्चच्च लघुन वैः समं नादा दशपञ्चच्च नाडिका ते मुहूर्तप्रहर षड्याम शब्दभावदृढाम पादसाप्त फलोन्मानं चतुर्भिश्चतुरङ्कुलैः स्वर्णभाषैः कृतचित्रं यावत् प्रस्थजलप्रदम् यामश्चत्वारो मर्त्याणम् अह्नि उभे पक्षपश्च दशाहाणे शुक्लः कृष्णस्य मानतः तयोः समुच्चयो मासः पितॄणां तदहर्निशम् तौ दावृदो षडयनं तौ दावृदुः षड्यनं दक्षिणं चोत्तरं विदिवि तौ दावृदुः षड्यनं दक्षिणं चोत्तरं दिवि अयने चाहनि राहुर्वत्सरः द्वादशस्मृतः संवत्सर सदम प्रणम परमायो निरूपितम् ग्रहक्षतारा चक्रस्थः परमान्वादिना जगत् संवत्सरावसानेन पर्यत्यनिमिषो विभुः संवत्सर परिवत्सर इडावत्सर एव च अणुवत्सरो वत्सरश्च विदुरैवं प्रभाष्यते यः सूर्यशक्तिं गुरुतो स्वसयन् स्वशक्त्या पुंसा अब्रमाय दिवितावति भूतभेदः कालक्रिया गुणभयं हृदिभिर्विषण्वंस्तस्मै बलिं हरद वत्सर पञ्चकाय पितृवाच पितृदेव मनुष्याणाम् आयुः परमिदं स्मृतम् परेशं कतिमाचक्ष्व ये स्युः कल्पात् बहिर्विदः भगवान् वेदकालस्य कतिम भगवतो ननु यस्वं विचक्षते धीरा योगरात्तेन चक्षुषा मैत्रीवाच कृतं चेदत्पावरं च कलिश्चेदि चतुर्युगं विव्यत्वादशभिर्वर्षैः सावधानं निरूपितं चत्वारि ते चैकं तदादिश यथाक्रमं संख्यादानि सहस्राणि त्रिगुणानि शतानि च संख्यांशयोरन्तरेण यकाल सदसंज्ञयोः तमेवाहुर्युगं तज्ञा यत्र धर्मो विधीयते धर्मश्चतुष्पान् मनुजान् कृते समनुवर्तते स एवान्येषु अधर्मेणः येदि पादेन वर्तता त्रिलोक्यः युगसहस्रं बहिराब्रह्मणो दिनं तावत्येव निषादाद यन्निमीलति विश्वशुक् निशावसान आरब्धः लोककल्पानुवर्तते यावद्दिनं भगवतो मनुन् मुञ्चश्चतुर्दश संसं कालं मनुर्भुङ्क्ते साधिकां ह्येकसप्ततिं मन्वन्तरेषु मनुवंस्तत्त्वंस्य ऋषयः भवन्ति चैव युगपत् सुरेशाश्चानु ये च तान् एष दैनन्दिनः सर्गो ब्राह्मस्त्रैलोक्य वर्तनः दीर्घं पितृदेवानां सम्भवो यत्र कर्मभिः मन्वन्तरेष भगवान् विप्रसत्त्वं समुत्थिभिः मन्वादिभिर्हितम् विश्वम् अवद्युदितः पौरुषः तमो मात्रमुपादाय प्रतिसंवृत्तविक्रमः कालेन अणुगदा शेष आस्ते दुष्टिमविन्द्राख्ये तमेव अन्व अभिधीयन्ते लोका भूरातयस्त्रयः निशायाम अणुवृत्तायां निर्मुक्त शशिभास्करं त्रैलोक्याम दह्यमाणायां शक्त्या संघर्षणात्मिना यान्ति ऊष्मणा महर्लोकजनं पृक्पादयो अत्थिताः तावत् त्रिभुवनं सत्यः कल्पान्तैदित्
अल्पान्तैदित सिन्तवः प्लावयन्तु खडाडोप चण्डवादे ऋतोर्मयः अन्तसदस्मिन् सरलः अस्ते अनन्तासनो हरिः योगनिद्रा अनिमिलाक्षः स्तूयमानो जनालयैः एवं वितरि अहोरात्रैः कालगत्योपलक्षितैः अभक्षितं युवास्याभिः परमायुर्वयशतं यदत्तमायुषस्तस्य परात्तम् अभिधीयते पूर्वः परात्तो अवक्रान्तो शबर अत्यप्रवर्तते पूर्वस्यादौ परात्तस्य ब्राह्मणाम महानपुत् अल्पो यत्र भवत् ब्रह्म शब्दब्रह्मेदि यं विदुः तस्य पचान्ते कल्पो अभूत् यम पात्वम् अभिचक्षते यत् हरेर्नापि सरसः आसिल्लोक सरोरुहम् अयं तु कथित कल्पो कल्पः तृतीयस्यापि वारः इति विख्यातः यत्र आसीत् सुखरो हरिः कालो अयमत्विपरात्ताक्यः निमेष उपचर्यते अव्यकृतस्यानन्तस्य अनतिर्जगदात्मनः कालो अयम परमान्वादिः त्रिपरात्तान्त ईश्वरः नैवेशितं प्रभुर्भुम्न ईश्वरो दाममानिनं विगारैः सहितो युक्तः विगारैः सहितो युक्तः विशेषादिभिरावृतः आण्डकोश बहिरयम् 50 कोटिविस्तृतः दशोत्तराधिकैर्यत्र प्रविष्ट परमाणुवत् लक्ष्यते अन्तर्गताश्चान्ये कोटिशो खण्डराश्रयः तदाहुरक्षरं ब्रह्म सर्वकारणकारणं विष्णोर्धाम परं साक्षात् पुरुषस्य महात्मनः श्रीहरे नमः शरणे नमः जीवनस्मरणं गोविन्द गोविन्द अदत्वादसत्यः मैत्रिवाच विदिते वर्णित कक्षतः कालाख्य परमात्मनः महिमा वेद कल्पादः यथा साक्षित् निबोध में ससज्जाक्र अंधतामिश्रम तामिश्रम आदिकृत महामोहं च तमश्चाज्ञानवर्तयः दृष्ट्वा पापि यस्यन् सृष्टिं तन्नात्मानं बहु अमन्यत भगवद्ज्ञानबोधेन मनसान्यां तदो असृजत् सनकं च सनन्तं च सनातनम् अदात्मभोः सनत्कुमारं च मुनिन् निष्क्रियान् उत्पद्यते सः तान् बभाष्य स्वभुः पुत्रान् प्रजा सृजत् पुत्रकाः तन्नेच्छन् मोक्षधर्माणो वासुदेवपरायणाः तन्नेच्छन् मोक्षधर्माणः वासुदेवपरायणाः सो अवत्याद सुतैर्येवं प्रत्याख्याद अनुशासनैः क्रोधं दर्पशकं जातं नियन्तुम् उपचक्रमे दिया निगृह्यमाणो अभिः ब्रुवर्मत्यात् प्रजापतेः सत्याचायत तन्मन्युः कुमारो नीललोहितः सवैर्रोध देवानां पूर्वजो भगवान् पवः नामानि गुरुमे दादः स्थानानि च जगद्गुरो इति तस्य वशस्पद्मात्मो भगवान् परिपालयन् आप्यदात्तपत्रया वाचा मा रोदिस्तत् करोमि ते यदरोधि सरश्रेष्ठ सोत्वेकैव बालकः ततस्त्वाम् अभिदास्यन्ति नाम्ना रुद्र इति प्रजः इदिन्द्रियान् असुर्व्योम वायुरग्निर्जलं महि सूर्यश्चन्द्रस्तपश्चैव स्थानान्यग्रे कृदानि मे मन्युर्मणोर्महीनसो महान् शिव ऋतत्वचः उक्ररेद ववक्कालुः वामदेव धृतव्रतः दीर्वृत्तिर्उसनो उमा च निर्युत् सर्भिर्इलाम्बिका निर्युत् सर्भिः इलाम्बिका इरावதி सदा दीक्षा रुद्रान्यो रुद्रदे स्त्रियः गृहानैतानि नामानि स्थानानि च सयोषणः एव सुच प्रजाभक्तिः प्रजानामसि यत्पदिः इत्यादश्च गुरुणा भगवन् नीललोहितः सत्त्वकृतिः स्वभावेन ससज्जात्म समास्प्रजाः रुद्राणां रुद्रसृष्टाणां समन्तात् वसतां जगत् निसाम्यासङ्ख्यसो योदान्य प्रजापतिरासङ्कत अलम प्रजाभिः सृष्टाभिर्यतृषिभिः सुरोत्तम यद्मया सह दहन्दिभिर्दिशश्चक्षुर्भिरुल्पणैः तव आदिष्टवत्सन्ते सर्वभूतसुखावहं तवसैव यथा पूर्वं सृष्टा विश्वमिदं भवान् तवसैव परं ज्योतिर्भगवन्तम् अलोक्षजं सर्वभूतगुहावासम् अंजसा विन्दते पुमान् मैत्रिवाच एवम् आत्मभुवा आदिष्टः परिक्रम्य गिरां पदिं बाणमित्यामुम् आमन्त्र्य विवेश तपसे वनम् आदाविद्यायत सद्गम दशपुत्रा प्रजज्ञरे भगवच्छक्तियुक्तस्य लोकसन्तानहेतवः मरीचि अत्रि अङ्ग्रसौ
पुलस्त्य पुलः क्रतुः प्रगुल्पशिष्टो दक्षश्च तस्मस्तत्र नारदः उत्सङ्गो नारदो जग्ने चक्षुः अंगुष्ठ स्वयंभुवः प्राणात् वसिष्ठ संजातो बृहस्पति हरात् क्रतुः पुलहो नाभिदो जग्ने पुलस्त्यः कर्णयोर्ऋषिः अंगिरामहुतो अक्ष्णो अतिर्मरीचिर्मनसो अभवत् धर्मस्थानात् दक्षिणदो यत्र नारायण स्वयं अधर्मपृष्ठदो यन्मान मृत्युर्लोक भयङ्करः प्रतिकामो ब्रुव क्रोधो लोभश्चादरदश्चात् अस्यात् वाक् सिन्धवो मेट्रा निर्वृतिः पायोर् अघाशयः छायाय कर्तव्य जग्नेः देवहूत्य पतिप्रभुः मनसो देहदश्चेतं जग्ने विश्वकृतो जगत् वाचं दहितरं तन्वीम स्वयंभुर्हरिं मनः अकामं सखमे श्रद्धः सकाम इति न श्रुतं तम अधर्म्य कृतमधिम्य विलोक्यः पितरं सुतः मरीचिमुख्यः मुनयो यशं पातु प्रत्यबोधयत्न ऐतत्पूर्वः कृतं त्वत्य न करिष्यन्ति चापरे यत्त्वं दुहितरं दच्चेर् ऐतत्पूर्वः कृतं त्वत्ये न करिष्यन्ति चापरे यत्त्वं दुहितरं कच्चेर् अनिगृह्याङ्कजं प्रभुः देजीयसाम् अभिषेदन्न सुश्लोक्यम् देजीयसाम् अभिषेदन्न सुश्लोक्यम् जगद्गुरो यत्तमम् अनुतिष्ठन् वै लोकः क्षेमाय कल्पते तस्मै नमो भगवते य इदमस्मै नरोचिषा आत्मस्थं व्यञ्जयामास स धर्मं पादुमर्हति तस्मै नमो भगवते य इदमस्मै नरोचिषा आत्मस्थं व्यञ्जयामास स धर्मं पादुमर्हति स इत्थं गणदः पुत्रान् पुरो दृष्ट्वा प्रजापतिपदिस्तन्वन् तत्याज विडितस्तदा तां दशौ जकृर्घोराम नैखारम यद्विदुस्तमः कदाचित् ध्यायतः षष्ठुर्वेद आसं चतुर्मुखान्ते कथं शक्ष्याम्यहं लोकान् समवेदान् यदा पुरा चातुर्हृतं कर्मतन्त्रम् उपवेदनैः सह धर्मस्य पादश्चत्वारस्य तदैव आश्रमवृत्तयः द्रुवाच सवे विश्वसृजां येषु वेदादीन् बहुधा असृजत् येन असृजत् वेदस्तस्मै ब्रूहि तपोधन मैत्रेवाच रुक्यजसाम अथर्वाक्यान् वेदान् पूर्वादिभिर्मुखैः शस्त्रमिज्यं स्तुतिस्तोमं प्रायश्चित्तं यदात् कर्मात् आयुर्वेदं धनुर्वेदं गान्धर्वं वेदमात्मनः स्थापत्यमश्चासृजत् वेदं क्रमात् पूर्वादिभिर्मुखैः इतिहासपुराणानि पञ्चमं वेदमीश्वरः सर्वप्यजेव वस्त्रप्यः ससृजे सर्वदर्शनः षोडशयुक्तौ पूर्वपत्रात् पुरुष अग्निष्टु दावद आप्तर्याम अधिरात्रौ च वाजपेयं सघोसपं वेद्यं दानं तपः सत्यं धर्मस्येति पदानि च आश्रमांश्च यदा संख्यम् असृजत् सकलवृत्तिभिः सावित्रं प्राजापत्यं च ब्राह्मं तच्चाद बृहत्तदा वार्ता संजयशालीन शिलोञ्च इति वै गृहे वैगानस वाळगिल्यौ औदुम्बर पेनबा बने न्यासे कुडीचके पूर्वं बह्वोदो हंस निष्क्रियौ आन्वीक्षिके त्रयी वार्ता दण्डनीतिस्तथैव च एवं व्याहृदयश्चासन् प्रणवो ह्यस्य दह्रतः तयोष्णिक आसिल लोमप्य गायत्री च त्वचो विभोः त्रिष्टुमांसस्नुदो अनुष्टुप् जगत्यस्नः प्रजापतेः मज्जायः पङ्क्तिरुत्पन्नाः त्रिष्टुमांसास्नुदो अनुष्टुप् जगत्यस्नः प्रजापतेः मज्जायः पङ्क्तिरुत्पन्ना बृहति प्राणदो अभवत् स्पर्शस्तस्य अभवज्जीवः स्परो देह उदाहृतः पुष्पाणम् इन्द्रियान् व्याहुर् अन्धस्ता बलमात्मनः स्वरा शब्द विहारेण भवन्ति स्म प्रजापतेः शब्द ब्रह्मात्मनस्तस्य व्यक्तात्मनः परः ब्रह्मापपादि ततः नानाशक्ति बुब्रह्मितः ततः अपराम् उपादाय स सर्गाय मनोदते ऋषीणां भूरि वीर्याणाम् अपि सर्गम् अभिस्तृतम् आत्मा तत्त्वतः भूयश्चिन्तयामास कौरव अहो अद्भुतमेदन्मेः व्यापृतस्यापि नित्यता न ह्येदन्ते प्रजानूनं दैवमत्र विघातकम् एवं युक्तकृतस्तस्य दैवं चापेक्षितस्तदा कस्य रूपम् अपततेत
यत्कायम् अभिचक्षते ताप्यं रूप विभागाप्यम मिदनम समुपत्यते यस्तु तत्र पुमान् अबुन् मनु स्वायंभुवस्पराट् स्त्रीयाः आसीत् चतुरो वाक्या महेश्यस्य महात्मनः ततः मिदनधर्मेणः प्रजः ह्येदां बभुविरे स चापि सतरूपायां पंजाबत्यन् अजिजनत् प्रियप्रदोत्तानपादो दशः कन्याश्च भारत आहुति देवहूतिश्च प्रसूतिरिति सप्तम आहुतिं ऋषिके प्रादत्त कर्तमायतु मध्यमं दक्षायादात् प्रसूतिं च यदा आपूरितं जगत् श्री हरे नमः श्री हरे नमः श्री हरे नमः கோபிகாட்சியம் லட்சுமண கோவிந்த கோவிந்தா. அருமையான வராக அவதாரம். இந்த அத்தியாயத்துல சுருக்கமா வராக அவதாரம் சொல்லப்படுகிறது. அதோட பூர்த்தி பண்ணிப்போம். ராம ராம ராம. அதத்ரயத சத்தியக ஸ்ரீ சுகவாச்ச சம்யவாச்சம். அதாவது 13வது அத்தியாயம் வராக அவதாரம் சுருக்கமா சொல்ல போறாரு. பார்க்கலாம் எல்லாருக்கும். अदत्वयद सत्ययः श्री सुवाच निसंख्यवाचम् अदतो मुनेः पुण्यतमान्धवः पूज्य पप्रच्छ गौरव्यः वासुदेव कथातुदः विद्राद्रुद्रभुवाच सवै स्वायंभुव सम्राट् प्रियपुत्र स्वयंभुवः प्रतिरप्य प्रियं पत्नीं किं चकार तदो मुने चरितं तस्य राजर्षे आदिराजस्य सत्तम ब्रूहि मे शततानाय विश्वक्सेन आश्रयो ह्यसौ श्रुतस्य पुंसां शुचिरसमस्य नन्वञ्जसासुर्भिरीडितः यत्तद्गुणान् श्रवणं मुहन्त पादारविन्दं हृदयेषु येषां श्री शुभवाच यदि ब्रुवाणं विदरं विनीतं सहस्रशिष्ण चरणोपदानं सहस्ररोम भगवत् कदायां प्रणीयमाणो मुनिरप्यचष्ट. मैत्रिवाच यदा स्वभाग्या साकं जातः स्वयंभुवो मनुः प्राञ्जलि प्रणतश्चेदं वेदकर्तुम् अपाशत त्वमेक सर्वभूतानां जन्मकृत्यवृत्तितः अदा विना प्रजानां ते शुश्रूषा केन वा भवेत् तत्पितेहि नमस्तुभ्यं कर्मस्फीत्य आत्मशक्तिषु यत्कृत्येह यशो विश्वकम् यत्कृत्वेह यशो विश्वक् अमुत्र च भवेद्गतिः. ब्रह्मवाच प्रीतस्तुभ्यमहं तात स्वस्ति तात्वान् श्रुतीश्वर यन्निर्व्यलेखेन हृदा साधिमेत्यात्मनार्पितं एतावत्यात्मचैर्वीर कार्यख्यपचितिर्गुरौ शक्त्या प्रमत्य गृह्येत सादरं कथमत्सरैः सत्वम् अस्याम् अपत्यानि सदृशानि आत्मनो गुणैः उत्पाद्य सासधर्मेण काम्यज्ञः पुरुषं यज परं शुश्रूषणं मह्यं स्यात् प्रजात् रक्षया यद्रुप भगवंस्ते प्रजापत्तुः ऋषिकेशो अनुदृश्यति. येषां न दुष्टो भगवान् यज्ञलिङ्गो जनार्दनः तेषां समोहि अवर्ताय यदात्मा नातृत स्वयं. अनुर्वाच आदेशे अहं भगवतो तत्तेयमीव सूदन स्थानं त्रिखाण जानीहि न जान मम च प्रभो यदोक सर्वसत्त्वानां महिमग्ना महाम्बसि अस्य उत्तरणे यत्नो देवदेव्या विधीयताम्. मैत्रिवाच परमेष्टिस्त्वमामर्त्ये तदा सन्नाम अपेक्ष्यकाम कदमेनाम समुन्नेष्य इति तत्यो दियाचिरम सुजदमे क्षितिद्वार्भिः प्लाव्यमाणा रसां कदा अतत्र किम् अनुष्ठेयम् अस्माभिः सर्गयोजतैः यस्याहं हृदयादासं स ईशो विदतादमे इत्यभिज्ञायदो नासा विवरात् सहसानघ वराहदोः निरगात् अङ्गुष्ठपरिमाणकः इत्यभिज्ञायदो नासा विवरात् सहसानघ वराहदोः निरगात् अङ्गुष्ठपरिमाणकः तस्यापि पश्यतस्तस्कस्त क्षणेन किल भारत गजमात्र प्रबोधते ततत्पुदम् अबुन्महत्. नारायण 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 नारायण. वराहदोः निरगात् अङ्गुष्ठपरिमाणकः इत्यभिज्ञायदो नासा विवरात् सहसानघ वराहदोः निरगात् अङ्गुष्ठपरिमाणकः तस्यापि पश्यतस्कस्तः क्षणेन किल भारत गजमात्र प्रभवृते तदत्पुदम् अबुन्महत्. मरीच विप्रैः कृत कुमारैर्मनुना सह दृष्ट्वा तत्सौकरं रूपं तत्कयामास चित्रता किमेतत् सौकरव्याजं सत्त्वन्तिज्यम् अवस्थितम् अहो वदाश्चर्यमिदं नासायां मे विनिश्रुतं पृष्ठ अङ्गुष्ठशिरो मात्रः क्षणात् खण्डशिलासमः आविष्कृत्य भगवान् येष यज्ञमे केतयन्मनः इति मीमांसतस्तस्य ब्रह्मणः सकसूनिभिः भगवान् यज्ञपुरुषो जगज्जागेन्द्र सन्निभः ब्रह्माणं हर्षयामास हरिस्तांश्च द्विजोत्तमान् स्वगर्जितेन खगुपः प्रतिस्पणयता विभुः इशं यदेकत्करितं सुकेत शयिष्णुमायामयसूकरस्य जनस्तव सत्तनिवासिनस्ते त्रिभिर्प्रवित्रिर्मुनयो अगृह्णन् स्म तेषां सतं वेदविधानमूर्तिः ब्रह्मावतार्यात्मगुणानुवादं
विनत्य भूय विपुतोदयाय यजंत्रलीलो जलमाविवेश उक्षिप्त बाल कचर खडोर षडा विदन्वन हररोम सत्वक सुर खुराहत अप्र सेतम सईक्षा ज्योतिर्पपासे भगवन महित्र गाणेन प्रत्यापतिम विजिक्रण्य क्रोडापदेश स्वयमत्परांगः हरलदंसाप्य करलदृत्याम उत्पिक्ष्य विभ्राण प्रणदो अभिषत्कम स वज्र खगोडांग स वज्र कोडांग निपात वेग विशीर्ण कुक्षि स्तनयन भूतन्बाण्य वसुष्ट तिर्कोर्पिन पुजे रिवात्त चक्रोश यज्ञस्पर पाहि मेदि परिहिक्षरप्रे तरयं तथा अब वद उद्वार भारम त्रिपरु रसायम अदर्शगाम तत्र सुसुप सतक्रे याम जीवदानिम स्वयमप्य तत् स्वतम श्रीगोत्रत्य महिम निमग्नम स उत्तिरः संरुचे रसायाः तत्राभिदत्यं करियापदन्तं सुनाप सन्दीपित तीव्रमन्युः जगाण सुल्तानम असह्य विक्रमं सलेल एवं मृगराडि वांपसी तत्रक्त पंकांगिद खंडदुंडो यदा गजंतो जगदिं विपिन्तन् तमाललीलं सददंत गोष्ठ्या स्वां गुक्षिपन्तं गजलीलयांग प्रत्यय बत्तांजलियो अनुवागैः विरिंच मुख्या उपदस्तुरीशम ऋषिवचुः चितं चितं ते अजित यज्ञपावन त्रयं दलं स्वां परितन्पदे नमः यत्र मुखत्तेषु निलिर्व्युः आत्परास्तस्मै नमः कारणसुगरायते रूपं तवेदन्ननु दुष्कृतात्मनं दुर्दर्शनं देव यतत्परात्मकं छन्दांसि यस्य क्वचित् बर्हिरोमः स्वाज्यम् आज्यम् छन्दांसि यस्य क्वचित् बर्हिरोमः आज्यं दृशे त्वंदृशु चातुर्होत्रम छन्दांसि यस्य क्वचित् बर्हिरोमस्त आज्यम दृशि त्वंदृशु चातुर्होत्रम सुक्दुंड आसित सुरवयीसा नासिगर इडोदरो चमस कर्णतंत्रे प्रासित्रमास्य प्रसने गृहास्तु देव चर्वणं ते यश्चर्वणं ते भगवन् अग्निहोत्रम दक्षिण जन्मोपसद शिरोधरमत्वं प्रायणयोदय दीयदप्ष्टः दिक्वा प्रवक्यस्तव शीर्षकं कृतोः सप्त्याव सत्यं चतयो असवो हिते सोमस्तुदेतः सवणान् अवस्थितिः संस्था विवेदस्तव देवतातवः सत्राणि सर्वाणि शरीर सन्धिस्त्वं सर्वयज्ञकृतिर् इष्टिवन्तनः नमो नमस्ताखिलवन्त देवता द्रव्याय सर्वकृतवे प्रियात्मने वैराग्यभक्त्यात्मजयानुभावित ज्ञानाय विद्या गुरवे नमो नमः तं शक्रकोट्य भगवत्स्त्वया त्रुता विराजते भूतरभूसभूतरा यदा वणान्यच्छरदो तदा त्रुता मदङ्गचन्द्रस्य सपत्र पद्मिनी त्रयीमयं रूपमिदं च सौघरम भूमण्डलेनाद तदा त्रुदेन ते सकास्ते शृङ्गडगणेन भूयसा पुराचलयन्त्रस्य यदैव विप्रमः संस्थापये नम जगताम सतस्तुषाम लोकाय पत्नीमसि मातरं पिता यदेम चास्यै नमसा सगत्वया यस्यां स्वदेजो अग्निविवारणावताः कसतदीतान्य यदमस्तम कह शतदीतान्यदमस्तव तान्यद कसतदीतान्यदमस्तव प्रभो रसां लगताया भुव उद्विपर्हणम न विस्मय सर्वत्रैः विस्मये यो माययेदम ससुजे अधिविस्मयम विदुन्वदा वेदमयं निजं बभुः जनस्तप सत्यनिवासिनो वयं सदाशिकोत्तुत शिवाम्बुबिन्दुभिः विमृज्यमाणां वृषमीश भाविताः सवैवत पृष्ठमधिस्तवैषते यत्कर्मणाम पारम अपारकर्मणः यज्योगमायागुणयोगमोहितं विश्वं मम समस्तं भगवन् विदेहिशं यज्योगमायागुणयोगमोहितं विश्वं समस्तं भगवन् विदेहिशं मैत्रीवाच इत्युपस्थेयमानस्तेर्मुनिभिर्ब्रह्मवादिभिः सरले स्वकुराक्रान्त उपादत्त विधावणिं स युक्तं भगवन् पूर्वीं विश्वक्सेन प्रजापतिः रसायः ललियोन्नीताम् अप्सून्यस्ति जयो हरिः य एवमेतं हरिमेधसो हरिः कथं सुपत्रं कथनीयमायिनः शृण्वेद भक्त्या श्रवयेद वसतिं जनार्दनस्य सुहृति प्रसीदति तस्मिन् प्रसन्ने सहलाशिषं प्रभौ किं दुर्लभं दाभिरलं लभात्मभिः अनन्यदृष्ट्या वजदं गुहाशयः स्वयं विदत्ते स्वगतिं परपराम ओ नाम लोके पुरुषार्थसारवित् पुराकथनं भगवत्कथासुधां ओ नाम लोके पुरुषार्थसारवित् पुराकथनं भगवत्कथासुधाम् आवीय कर्णाञ्जलिर्भवा अबहाम् अहो आवीय कर्णाञ्जलिर्भवा अबहाम् अहो लज्जेद विना नरेतनम् इति श्रीमद्भागवते महापुराणसंहितायां तृतीयस्कन्धे वराह प्रादुर्भाव अनुवर्णने त्रयोदशोऽध्यायः श्री हरे नमः श्री हरे नमः श्री हरे नमः गोपिका जीवनस्मरण गोविंद गोविंद जय जानिकांत स्मरण जय जय राम राम साधु लिखी जय
கொஞ்சம் ரெஸ்ட் எடுத்துட்டு அப்புறம் பாராயணம் பண்ணலாம். ராம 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 பா. ராம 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 ராம.